श्रीगुरुभ्यो नमः। सदाशिवसमारम्भां शंकराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्री सद्गुरुचरणारविन्दाभ्यां नमः। जगद्गुरूणाम् अनुग्रह विशेषेण स्थापितस्य अस्य परिसरस्य समुन्नतिं सर्वे वयं पश्यामः। कुलपतीनां श्रीनिवास वर्केडिवर्याणाम् आदेशानुसारम् अत्र भारतीय दर्शन अध्ययन अनुसंधान केन्द्रं स्थापितं वर्तते। तद्वारा अयं द्वितीयः कार्यक्रमः। प्रथमकार्यक्रमः कार्यशाला आसीत्। अत्र द्वितीयकार्यक्रमः विद्वद्गोष्ठी इति। तत्र लोकेषु प्रथितयशस्कानाम् आचार्याणां व्याख्यानं भवतु, अनेन छात्राणां विदुषाञ्च उपयोगः भवतु इति दृष्ट्या इयं विद्वद्गोष्ठी अत्र आयोजिता वर्तते, त्रिदिवसीया। तत्र नैकशास्त्रनदेष्णाः विष्णुपदमहापात्राः अस्माकम् अत्र उद्घाटकत्वेन सम्प्राप्ताः वर्तन्ते। ते च विश्वप्रसिद्धानां वसिष्ठत्रिपाठिवर्याणाम् अन्तेवासिनः। तेषां निकटे न्यायादिदर्शनम् अधीतवन्तः। एवम् इदानीं लाल् बहदूर् शास्त्री विश्वविद्यालये कार्यं कुर्वाणाः न्यायविभागस्य अध्यक्षस्थानं तत्र वहन्ति। विद्यावाचस्पतिः इत्यादि बिरुदैः सम्मानिताः, बादरायणपुरस्कारा सम्मानिताः, राष्ट्रपतिसम्मानेन पुरस्कृताः, विद्वद्भूषण इत्यादि बिरुदैः अलङ्कृताः इमे पण्डितवर्याः बहुविध ग्रन्थ आविष्करणकार्येषु अपि निमग्नाः वर्तन्ते। दशाधिकग्रन्थाः एतैः आचार्यैः सम्पादिताः। इतोपि 5 ग्रन्थाः इदानीं सम्पादनीयाः वर्तन्ते। तादृशाः विद्वद्वरेण्याः अस्माकम् अत्र सम्प्राप्ताः वर्तन्ते। ते अत्र सत्रार्धे अध्यक्षस्थानं वहन्ति। तेषां स्वागतं व्याहरामि। एवमेव सन्दीपशर्मवर्याः प्रथित विद्वांसः देवदत्तपाटीलवर्याणां विश्वविख्यातानां विदुषाम् अन्तेवासिनः। ते च उज्जयिन्यां स्वकीय पाठशालायां न्यायादिशास्त्रम् अध्यापयन्ति। शोधादिकार्येषु निष्णाताः वर्तन्ते। ते च अत्र अस्माकं पुण्यवशात् सम्प्राप्ताः। ते इन्द्रियपरीक्षा इति विषये स्वीयपत्रं प्रस्तुन्वन्ति। तेभ्यः अपि स्वागतं व्याहरामि। अध्यक्षवर्येभ्यः पुष्पगुच्छप्रदानेन स्वागतं व्याहरन्तु इति राघवेन्द्रवर्यान् सम्प्रार्थये। आदर्शवर्यान् प्रार्थये सन्दीपशर्मवर्येभ्यः पुष्पगुच्छं प्रदाय स्वागतं द्योतयन्तु इति। एवमेव अस्माकं न्यायविद्याशाखायाः छात्रः हितेशभट्टः अपि अत्र पत्रप्रस्तुतिं करोति। जैनदर्शने प्रत्यक्षविचारः इति तस्य विषयः वर्तते। तस्यापि सन्दर्भेऽस्मिन् स्वागतं व्याहरामि। पुष्पगुच्छप्रदानेन स्वागतं व्याहरन्तु इति गोविन्दवर्यान् सम्प्रार्थये। सर्वेभ्यः स्वागतम्। एवम् अत्र बहवः अध्यापकाः दर्शनविभागीयाः उपस्थिताः वर्तन्ते। इतोपि आगमिष्यन्ति। तेभ्यः सर्वेभ्यः अपि स्वागतं व्याहरामि। एवम् अस्माकं दर्शनछात्राः अपि सर्वे अत्र
उपस्थिताः वर्तन्ते तेभ्योऽपि स्वागतं व्याहृत्य अग्रे कार्यक्रमं नेतुम् अध्यक्षान् अनुमतिं सम्प्रार्थये। अधुना संदीप शर्मा वर्याः अस्माकं छात्रः हितेश भट्टवर्यः स्वीयपत्रं प्रस्तौति। शान्तं शाश्वतमप्रमेयमनघं निर्वाणशान्तिप्रदं ब्रह्मा शम्भुफणीन्द्रसेविमनिसं वेदान्तवेद्यं विभुं रामाख्यं जगदीश्वरं सुरगुरुं मायामनुष्यं हरिं वन्देऽहं करुणाकरं रघुवरं भूपालचूडामणिं। श्रीगुरुभ्यो नमः। विद्वत्तल्लजान् आचार्यान् प्रणम्य अहमद्य अस्यां विद्वद्गोष्ठ्यां जैनदर्शने प्रत्यक्षस्वरूपं यथामति प्रस्तोतुम् इच्छामि। तत्र आत्मनः परमहितप्रतिपादनं जैनदर्शनस्य परमं प्रयोजनं भवति। आत्मनः परमहितं तु मोक्षः, स एव पुरुषार्थशब्देन उच्यते। मोक्षश्च बन्धहेत्वभावनिर्जराभ्यां कृत्स्नकर्म विप्रमोक्षः। अयं च मोक्षः न केवलात् ज्ञानात् नापि ज्ञाननिरपेक्षात् चारित्रात् नापि एतद्वयनिरपेक्षात् दर्शनात् अपितु समुदितैः त्रिभिः सम्यक्तु विशिष्टैः प्राप्यते। तद् रत्नत्रयम् इति उच्यते। सम्यक् ज्ञानं, सम्यक् चारित्रम् एवं सम्यक् दर्शनम्। एतत् त्रयाणां सम्मेलनमेव यदा अस्माकम् आत्मनि भवति तदानीमेव मोक्षाख्यः पुरुषार्थः प्राप्तुं शक्यते इति एतेषां मतं। तत्र तत्त्वार्थसूक्ते उक्तमपि सम्यक् दर्शन ज्ञानचरित्राणि मोक्षमार्गः इति। मोक्षं प्राप्तुम् आत्मेतरविवेकरूपं सम्यक् दर्शनम् अपेक्षितं भवति। आत्मेतरविवेकस्तु तत्त्वार्थश्रद्धानात् प्राप्यते। तत्र जीव अजीव आश्रव बन्ध संवर निर्जरा एवं मोक्ष इति सप्त तत्त्वार्थाः भवन्ति। तत्र संशय विपर्यय अनध्यवसाय रहितं साकारम् आत्मपरस्वरूपस्य ग्रहणं सम्यग्ज्ञानम् इति उक्तम्। तच्च सम्यग्ज्ञानं कथं प्राप्तुं शक्यते? तत्र उक्तं प्रमाणनैरधिगमः इति। इत्युक्ते सम्यग्ज्ञानप्राप्तेः साधनं भवति प्रमाणं नयश्च। तत्र किं नाम प्रमाणम् इति उच्यते। तत्र स्वपरव्यवसायी ज्ञानं प्रमाणम् इति। इत्युक्ते स्वं ज्ञानं परं विषयं तादृशं ज्ञानं विषयं च यः व्यवसाययति निश्चाययति तादृशं ज्ञानं प्रमाणम् इति। प्रमितिक्रियां प्रति च अस्य करणत्वम् एवं प्रकर्षेण संशयादिव्यवच्छेदेन मीयते परिच्छिद्यते वस्तुतत्वं येन इति तत्प्रमाणम्। प्रमितिक्रिया अज्ञाननाशात्मिका। यतोहि अज्ञानं ज्ञानमन्त्रेण न निवर्तते। व्यवसायकमेव प्रमाणमिति न सम्यक् स्वपरव्यवसायकं प्रमाणमिति क्रमशः उच्यते। इदानीम् आगच्छति। इदानीम् अज्ञानं यद् भवति तद् ज्ञानमन्तरेण न निवर्तते। अतः तस्यैव तत्र करणत्वं। यथा अन्धकारनाशने प्रदीपः हेतुः तस्य तद्विरोधित्वात् तथैव अज्ञाननाशे ज्ञानं। प्रमाणात्मकज्ञानस्य च अयं स्वभावः भवति यत् तत् स्वं परं च निश्चाययति एव। एवं च स्वपरव्यवसायित्वविशिष्टं ज्ञानं प्रमाणम्
इति लक्षणं लभ्यते। एवं संदिग्धस्यैव खलु निश्चयः क्रियते, नाम यत्र संशयो भवति तत्रैव खलु निश्चयस्य अवसरः। इदानीं स्वविषये निश्चयः कुतः सम्पादनीयः भवति इति किमपि अस्ति वा? इदानीं स्वं परञ्च निश्चिनोति इत्युक्तं। स्वम् इत्युक्ते ज्ञानमेव स्वीकरणीयं। ज्ञानविषये पुनः सन्देहस्य अवसरः नास्ति किल। इदानीं व्यवसायात्मकम् इत्युक्ते तत्रैव पर्यवसानं भवति। द्विधा स्वं नाम ज्ञानं वा प्रमाता वा तदपि भवति। तदपि सम्भवति। परश्च विषय एव परश्च विषयः विषय एव भवति। अतः तत्र व्यवसायात् नाम व्यवसायकमेव प्रमाणमिति उच्यते चेदपि अलं भवति। यतोहि स्वस्य निश्चयोपि व्यवसाय एव यदि अपेक्षितश्चेत्। किन्तु अत्र तस्य दलसार्थक्ये उच्यते। दलसार्थक्यं वर्तते, अतः इदानीं तदेव वदामि। स्वमित्यस्य पर इत्यस्य किमर्थं तत्र लक्षणे निवेशः कृतः? इदानीं लक्षणेऽस्मिन् दर्शने अति प्रसक्तिवारणाय ज्ञानमिति पदं निवेशितं। यतोहि दर्शनेपि स्वपरव्यवसायित्वं भवति। एवं स्वपरबोधकत्वम् इत्येव यदि वदामः, व्यवसायित्वं यदि न वदामः, तर्हि संशय विपर्यय अनध्यवसायादीनामपि प्रमाणत्वं स्यात्। अतः तद्वारणाय व्यवसायित्वम् इति उक्तम्। इदानीं ज्ञानस्य परोक्षत्वं ये अङ्गीकुर्वन्ति तेषां मतं निरसितुं स्वपदमुपात्तम् इति उक्तम्। ज्ञानस्य परोक्षत्वं ये अङ्गीकुर्वन्ति तेषां मतनिरसितुम् अत्र स्वपदमुपात्तम्। एतेषां मते ज्ञानं, एतेषां जैनानां मते ज्ञानं न तु अज्ञातं भवति, नापि तद्ज्ञातुं ज्ञानान्तरस्य अपेक्षा भवति। प्रकाशत्वम् अङ्गीकुर्वन्तु मीमांसकः। ज्ञानस्य तादृशः स्वभावः इति, अतः स्वपदमुपात्तम् इति उक्तम्। तर्हि सर्वदा प्रकाशते प्रकाशते इत्येव। अज्ञातं न भवति इत्युक्ते सर्वदा प्रकाशते। तत्र स्वपरव्यवसायि ज्ञानं प्रमाणमिति प्रमाणलक्षणमुक्तं। तस्य दलसार्थक्यविषये स्वपदं किमर्थम् उपात्तम् इत्युक्ते ज्ञानस्य परोक्षत्वं ये अङ्गीकुर्वन्ति तेषां मतं निरसितुम्। अतः स्वपदं स्वपरव्यवसायि ज्ञानं प्रमाणमिति। इदानीं बाह्यार्थः नास्ति इति ये ज्ञानाद्वैतवादिनः अथवा ब्रह्माद्वैतवादिनः ये सन्ति तेषां मतं निरसितुं परपदमुपात्तम् इति उक्तं। तत्र जैनमते जगति ज्ञानम् अथवा ब्रह्ममात्रं तत्त्वं न भवति, अपि तु तद्भिन्नं घटपटादिपदार्थाः अपि तत्त्वेन स्वीक्रियन्ते। अतः ते ये बाह्यार्थं न स्वीकुर्वन्ति तादृशमतं निरसितुं परपदमुपात्तम्। एवं च स्वपरव्यवसायि ज्ञानं प्रमाणम् इति लक्षणं लभ्यते। इदानीं प्रश्नः उदेति यत् सन्निकर्षस्य इन्द्रियस्य वा प्रमितिकरणत्वं सम्भवति खलु। यतोहि चक्षुषा प्रमिणोमि, धूमेन अनुमिनोमि, शब्देन विजानामि इत्यादिषु ज्ञानातिरिक्तानां पदार्थानां प्रमितिकरणत्वं दृश्यते। तत्र एतैः तावत् एवम् उच्यते, एते प्रयोगाः तावत् औपचारिकाः भवन्ति, अन्नं वै प्राणाः आयुर्वै घृतम् इत्यादिवत्। एतेषु स्थलेषु चक्षुरादीनां सहकारित्वं तु वर्तते, न तु करणत्वम्। अतः प्रमितिक्रियां प्रति साधकतमत्वरूपकरणत्वम् एतेषां नास्ति इत्यतः प्रमाणत्वम् एतेषां इन्द्रियादीनां प्रमाणत्वं वक्तुं न शक्यते। उक्तं च प्रमाणनिर्णयग्रन्थे इदमेव हि प्रमाणस्य प्रमाणत्वं यत् प्रमितिक्रियां प्रति साधकतमत्वेन करणत्वम् इति। चक्षुरादीनां तु अचेतनत्वात् स्वावभासनसामर्थ्यं नास्ति, अतः तेषां परावभासकत्वमपि नास्ति। अतः अस्वसंविदितानां स्वावभासने अशक्तानां चक्षुरादीनां परावभासकत्वं नास्ति। ज्ञानस्य स्वपरावभासकत्वम् अनुभवसिद्धमेव इति। यदि च सन्निकर्षः इन्द्रियं वा प्रमाणं स्यात् तदा सूक्ष्मव्यवहितविप्रकृष्टानाम् अर्थानाम् अग्रहणप्रसङ्गः तेन अर्हतस्य। यदि
सन्निकर्षस्य इन्द्रियस्य वा प्रमाणत्वं एतद् प्रमाणत्वं स्यात् तत् प्रमाणं स्यात् करणं स्यादिति तर्हि सूक्ष्मव्यवहितविप्रकृष्टानाम् अर्थानाम् अग्रहणप्रसङ्गः। इष्टापत्तिरेव खलु। अस्माकम् इष्टापत्तिः, किन्तु तेषां मते अर्हतः सर्वज्ञत्वं स्वीकृतम्, अतः तस्य सर्वज्ञत्वं भज्येत इति प्रत्यक्षप्रसङ्गः। इदं यद् लक्षणं तत् सार्वजनीनं खलु। केवलस्य अर्हता यथा ईश्वरविषये अस्माभिः पृथक् व्यवस्था क्रियते, अन्येषाम् अस्मदादीनां च अन्या काचित् व्यवस्था प्रत्यक्षलक्षणविषये। तद्वत् कश्चित् विभागः कर्तव्यः खलु। एकम् अनुगतं लक्षणं चेत् यदि अर्हतानुसारेण क्रियते चेत् व्याप्तं भवति। अस्माभिः क्रियते किन्तु अस्मत् सिद्धान्तानुसारमेव अस्माभिः व्यवस्था क्रियते। सा व्यवस्थापि सर्वैः अन्यैः अङ्गीक्रियते इति नास्ति। यतोहि अतः एतेपि यां व्यवस्थां कुर्वन्ति ते तदीय सिद्धान्तानुसारमेव कुर्वन्ति। किन्तु इदानीं साधनं ज्ञानम् एव भवति इत्युक्तं, तर्हि तस्य किं फलं? उच्यते तदेव हानोपादानोपेक्षा बुद्धयः फलम् इति सूत्रमुक्तम्। ज्ञानमित्यनेन किं वृत्तिः स्वीक्रियते वा? किं ज्ञानमिति नैयायिकसम्मतं ज्ञानं तदेव वा, अथवा वेदान्तिभिः उच्यमानं वा, किं वृत्तिरूपं वा, आत्मस्वरूपज्ञानं वा, किम्? आत्मस्वरूपज्ञानमित्येव। आत्मस्वरूपज्ञानम्। इदानीं सूक्ष्मव्यवहितविप्रकृष्टानाम् अर्थानाम् अग्रहणप्रसङ्गः तेन अर्हतः सर्वज्ञत्वं भज्येत इति उक्तम्। यतोहि ते इन्द्रियैः न सन्निकृष्यन्ते, एवमेव मनश्चक्षुर्भ्यां ज्ञानोत्पत्तिरपि न स्यात्, मनश्चक्षुषोः प्राप्यकारित्वाभावात् इति। अप्राप्यकारित्वं मनश्चक्षुषोः स्वीक्रियते। इन्द्रियस्य प्रमाणत्वे स्वीकृते प्रत्येकस्य इन्द्रियस्य पृथक् पृथक् विषयः न स्वीकर्तव्यः, यतोहि चक्षुषः रूपसन्निकर्षः भवति इत्यतः तत् रूपज्ञानजनकं भवति, तथैव चक्षुषः रसेन सह अपि सन्निकर्षः एतेषां मते भवति इत्यतः तेन रसज्ञानमपि भवेत्। इयमपि आपत्तिः इन्द्रियस्य प्रमाणत्वम् इति। इन्द्रियस्य प्रमाणत्वं चक्षुषा एव रसज्ञानमपि भवेत् इति आपत्तिः दत्ता। अतः इन्द्रियं वा सन्निकर्षः वा प्रमाणम् इति वक्तुं न शक्यते। इदानीं पुनः प्रश्नः भवति यत् ज्ञानं यदि प्रमाणं तदा तस्य फलं किञ्चित् अवश्यं वक्तव्यं, तादृशं फलं च किञ्चिदपि नास्ति इत्यतः प्रमाणं निष्फलमेव इति। एतस्य समाधानं परीक्षामुखसूत्रे उक्तं यत् सर्वेपि नाम व्यवधानं न चिन्ता कुर्वन्ति, नास्ति, सम्यक् चर्चा भवति दिव्या भवेत्। नाम सर्वेपि पदार्थाः सजातीयाः समानाः इति तु नास्ति खलु नास्ति। जगति। तस्मात् रूपम् अन्यादृशं वस्तु, रसः अन्यादृशः पदार्थः, तद्रीत्या चक्षुसन्निकर्षः रूपेण सह वर्तते चेत् यथा रूपस्य ग्रहणं तथा रसस्यापि ग्रहणं स्यात् इति तु वक्तुं न शक्यते। कुतः पदार्थस्य तथा स्वभावः यत् चक्षुषा न गृह्यते, योग्यता नास्ति। जैनमतेपि सर्वेषां पदार्थानां तुल्यस्वभावता तु नास्ति एव, तुल्यस्वभावता नास्ति। नास्ति एव। तर्हि इन्द्रियाणाम् अपि भेदो न कल्पनीयः, एकमेव इन्द्रियम्। इन्द्रियभेदः स्वीकृतः। अस्माकं एतद् ज्ञानेन्द्रियं पुनः मनं च विहाय मनः विहाय पुनः लब्धीन्द्रियम् उपयोगेन्द्रियम् इत्यपि पृथक् स्वीक्रियते। इन्द्रियस्य कारणत्वं न निराकृतं खलु, कारणत्वं न निराकृतम्। अतः तत् इन्द्रियं कारणत्वेन स्वीकृतम् इत्यत एव भवद्भिः दर्शिता अनुपपत्तिः वार्यते। यथा कारणम् असाधारणं कारणं प्रमाणं तु ज्ञानमेव, तत्सर्वं सहकारी कारणं भवति। परीक्षामुखसूत्रे उक्तम् अज्ञाननिवृत्तिर्हानोपादान उपेक्षाश्च फलम् इति। एतदेव न्यायभाष्येपि उक्तं, यदा सन्निकर्षः तदा ज्ञानं प्रमितिः, यदा ज्ञानं तदा हानोपादान उपेक्षाबुद्धयः फलम् इति। एवं च स्वपरावभासनसमर्थं सविकल्पकम्
अग्रहीतग्राहकं सम्यग्ज्ञानमेव अज्ञानम् अर्थे निवर्तयत् प्रमाणम् इति। अस्माकं तु कश्चित् क्रमभेदः अस्ति। नाम अज्ञानम् एकं फलम्, अज्ञाननिवृत्ति एकं फलं, ज्ञानस्य फलम् अज्ञाननिवृत्तिः। अज्ञाननिवृत्तौ सत्यां हानोपादान उपेक्षाबुद्धयः एतेषां तु समानं फलं सर्वेषां। यच्च स्व असंवेदकं निर्विकल्पकं गृहीतग्राहकम् अज्ञानरूपं भवति तत् कथञ्चिदपि प्रमाणं न भवति। छात्राः प्रश्नमर्हन्ति। एवं सम्यक् भवति इति छात्राः पृच्छन्ति। एवं च परीक्षामुखसूत्रे उक्तं माणिक्यनन्दिना अस्वसंविदितगृहीतार्थदर्शनसंशयादयः प्रमाणाभासाः इति। अन्येषाम् एतद् ज्ञानं विहाय अन्यस्य निर्विकल्पकादीनां सर्वेषां संशयादीनां प्रमाणत्वं नास्ति, प्रमाणाभासत्वमेव अस्ति इति तत्र परीक्षामुखसूत्रे उक्तम्। इदानीं ज्ञानं प्रमाणम् इति खलु उक्तं, अत्र प्रमाणमित्यनेन प्रमाकरणमिति वा अथवा ल्युट् कस्मिन् अर्थे? करणार्थेव। करणार्थेव। तर्हि संशयादयः किं प्रमाणानि न भवन्ति इत्युक्तौ को उक्तः? इत्युक्ते स्वपरव्यवसायी ज्ञानमेव ज्ञानं प्रमाणं तत्रापि ज्ञानं नाम आत्मनः स्वरूपभूतं ज्ञानं चेत् संशयादीनां प्रमाणत्व प्रसक्तिरेव नास्ति। वृत्तिरूपं ज्ञानं स्वीक्रियते चेत् वृत्तिरूपत्वात् संशयादीनामपि प्रमाणत्वम् अस्ति वा इति शङ्का उदेति। स्वरूपभूतं ज्ञानम् अत्र विवक्षितं चेत् संशयादीनां प्रामाण्यशङ्कैव नोदेति। कः अभिप्रायः? द्रष्टव्यम्। संशयादीनां प्रमाणत्वं नास्ति इति उक्तम्। संशयादीनां प्रमाणत्व प्रसक्तिरस्ति वा इति प्रश्नः। यतोहि ज्ञानं प्रमाणमिति उक्तं चेत् संशयोऽपि ज्ञानमेव अतः प्रमाणं भवतु इति आपाततः शङ्का। ज्ञानम् इत्यनेन किं ज्ञानं विवक्षितम्? आत्मनः स्वरूपभूतं ज्ञानं चेत् तर्हि वृत्त्युपहितम् आत्मनः स्वरूपभूतं ज्ञानं प्रमाणमिति वा इति वक्तव्यं भवति। तच्च प्रमाणं प्रत्यक्षपरोक्षभेदेन द्विविधं भवति। अक्षम् इन्द्रियं प्रति गतं कार्यत्वेन आश्रितं प्रत्यक्षम् इति, अथवा अश्नुते ज्ञानात्मना सर्वार्थान् व्याप्नोति इति अक्षः जीवः तं प्रति गतं प्रत्यक्षम् इति। कयोः केषां? किन्तु अत्र इदानीम् अत्र तत्र किमस्ति? जीवं व्याप्नोति इति, न तु विषयं व्याप्नोति। विषयमिति न, जीवम्। अतः अत्र आप्नोति इत्युक्ते आश्रयति, तिष्ठति, जीवमाश्रित्य तिष्ठति तथैव इति वा? पुनः तत्र ज्ञान अग्रे आगच्छति। ज्ञानं पञ्चविधमिति स्वीकृतं। मतिज्ञानं, श्रुतज्ञानम्, अवधिज्ञानं, मनःपर्ययज्ञानम् एवं केवलज्ञानं। तत्र वस्तुतः मतिज्ञानम् एवं श्रुतज्ञानम् इति द्वयं मिलित्वा प्रत्यक्षमिति अस्माभिः सामान्यतया व्यवह्रियते। एवं अवधिज्ञानं, केवलज्ञानं, मनःपर्ययज्ञानम् इति परोक्षमिति व्यवह्रियते। किन्तु एतेषां मते तावत् अवधिज्ञानं, मनःपर्ययज्ञानम् एवं केवलज्ञानम् एतत्त्रयमेव वस्तुतः प्रत्यक्षं। मतिज्ञानं, श्रुतज्ञानम् इति यदस्माभिः उच्यते तद् परोक्षमेव भवति इति अभिप्रायः अग्रे उच्यते मया। इदानीं तत्र स्पष्टतावत्वं प्रत्यक्षस्य लक्षणम् इति उक्तं। स्पष्टता च अनुमानप्रमाणादि परोक्षप्रमाणापेक्षया आधिक्येन विशेषप्रतिभासनम् इति। तत्र अष्टविधकर्माणि भवन्ति। ज्ञानावरणीयं कर्म, दर्शनावरणीयं कर्म, वेदनीयं कर्म, मोहनीयं कर्म, आयुः कर्म, नामकर्म, गोत्रं कर्म एवं अन्तरायकर्म। एतद् अष्टविधकर्मसु
ज्ञानावरणीयं कर्म एवं अन्तरायकर्मणि एकः भेदः वीर्यान्तरायः इति तयोः यदा क्षयोपशमः भवति क्षयोपशमः इत्युक्ते विद्यमानस्य कर्मणः नाशः एवं अनुदितस्य उपशमः इति यदा तथा भवति अनयोः अनुदितस्य उपशमः उपशमः अनुदितस्य नाम इत्युक्ते अभुक्तस्य कर्मणः अभुक्तस्य कर्मणः उपशमः किञ्चित् इदानीम् उदितमस्ति अभुक्तस्य इत्युक्ते सञ्चितस्य उपशमः निवृत्तिः। अतः अष्टविधकर्मसु एतद् ज्ञानावरणीयकर्मणः वीर्यान्तरायकर्मणश्च क्षयोपशमात् विशदतया आविर्भूतं यत् तद् ज्ञानं प्रत्यक्षम् इति उक्तम्। तच्च प्रत्यक्षं द्विविधं भवति, साम्व्यावहारिकम् एवं पारमार्थिकम्। तत्र सम्यक् निर्बाधः व्यवहारः प्रवृत्तिनिवृत्त्यात्मकः संव्यवहारः सः प्रयोजनम् अस्य इति साम्व्यावहारिकम्। एतच्च साम्व्यावहारिकप्रत्यक्षम् अपारमार्थिकं भवति, यतोहि अत्र इन्द्रियादीनाम् अपेक्षा भवति इत्यतः। तत्र सम्यग्ज्ञानं मति श्रुत अवधि मनःपर्यय केवल भेदेन पञ्चविधं भवति। एतेषु ज्ञानेषु आदिम ज्ञानद्वयं साम्व्यावहारिकं प्रत्यक्षं भवति, एवम् अवध्यादिरूपम् इन्द्रियादि अनपेक्षं तु पारमार्थिकं भवति। तत्र आत्ममात्रसन्निधिरपेक्षिता, अवधि मनःपर्यय एवं केवल ज्ञानम् इत्यत्र। एतत् साम्व्यावहारिकं प्रत्यक्षमपि द्विविधं भवति, इन्द्रियनिबन्धनम् एवं अनिन्द्रियनिबन्धनं। तत्र इन्द्रियनिबन्धनं स्पार्शन रासन घ्राणज चाक्षुष एवं श्रावणं भवति, मानसं तु अनिन्द्रियनिबन्धनं भवति। एतत् साम्व्यावहारिकप्रत्यक्षं तर्हि मनसः इन्द्रियत्वं नास्ति। एतत् साम्व्यावहारिकप्रत्यक्षं मतिश्रुतभेदात् द्विविधं भवति। तत्र मतिज्ञानं किं भवति इत्युक्ते ज्ञेयपदार्थस्य इन्द्रियविशेषस्य च सन्निकर्षे सति मनस्सहायेन यद्वस्तुबोधो उत्पद्यते तत् मतिज्ञानम् इति उच्यते। उक्तञ्च तद् इन्द्रिय अनिन्द्रियनिमित्तम् इति। तत्र किम् उदाहरणं? सामान्यतया कमपि सुखदुःखादिप्रत्यक्षं नैयायिकसम्मतम् अत्र अन्तर्भवति वा? प्रत्यक्षं भवति मानसम्। एतत् मतिज्ञानम् अवग्रह ईहा अपाय धारणाभेदा चतुर्विधं भवति। तत्र अवग्रहः इत्युक्ते विषयी सन्निपातानन्तर समुद्भूत सत्तामात्रगोचर दर्शनात् जातम् आद्यम् अवान्तर सामान्याकारविशिष्टवस्तुग्रहणम् अवग्रहः इति। इत्युक्ते अत्र विषयः भवति घटपटादिद्रव्यं, विषयी भवति चक्षुरादि इन्द्रियम्। आदौ तयोः सम्बन्धः भवति, तदनन्तरं समुद्भूतं सत्तामात्रविषयकं यद्दर्शनं निर्विकल्पकं प्रत्यक्षं, ततः जातम् अवान्तरैः सत्तापेक्षया अपररूपैः घटत्वादिभिः सामान्यैः विशिष्टं यद्वस्तु तस्य ग्रहणम् अयं घटः इति। अतः तद अयं घटः शुक्लं रूपम् इत्यादिकं प्रत्यक्षम् अवग्रहः इति उच्यते। सविकल्पकम् इत्यस्य अवग्रहः इति संज्ञा। सविकल्पम् इत्युक्ते एतद् मतिज्ञानम् इत्यादिकं सविकल्पकमेव भवति। निर्विकल्पकस्य ज्ञानम् इति संज्ञा एव नास्ति। निर्विकल्पकं दर्शनम् इत्येव दर्शनशब्देन व्यवहरन्ति। तदेव संज्ञाभेदः। इदानीम् इह अवगृहीतविशेषाकाङ्क्षणम् इह इति उक्तम्। अवग्रहेण विषयीकृतः यः घटपटादिपदार्थः अयं किं रूपः इति विशेषरूपेण आकाङ्क्षणं भवति इह। शुक्लरूपं किम् इति इच्छा इति वा? आकाङ्क्षा। इदानीं शुक्लरूप वत्वं शुक्लरूपवत् किमपि आकृति विशेषं दृष्ट्वा किम् इदं वलाका वा पताका वा इति किञ्चित् वलाका वा पताका वा इति संशयः न, किन्तु किञ्चित् आकाङ्क्षा जायते किम् अनेन किमिति। अवग्रहेण अयं घटः अयं पटः इति ज्ञानम् इत्युक्तं खलु शुक्लरूपमिति, तत् किमिति पुनः जिज्ञासा कुतो जायते इत्युक्ते तस्य इतोपि विशेषरूपेण किञ्चित् ज्ञानम् अपेक्षितम् इति। इतोपि विशेषं ज्ञातुम् इच्छति। विशेषं ज्ञातुम् इच्छति सः।
तदानीम् इह प्रवर्तते। किं वर्णीयः घटः विशेषरूपेण किञ्चित् इदानीं तस्य अग्रे उच्यते। इदानीं सामान्यतः किं भवति, कश्चन पुरुषः दृष्टश्चेत् तद् अवग्रहः इति उच्यते। पुनः किम् अयं दाक्षिणात्यः उत औत्तरीयः इति आकाङ्क्षा जायते। इदानीं तद् इह इति उच्यते। अनेन दाक्षिणात्येन भवितव्यम् इति किञ्चित् तस्य स्वरूपं दृष्ट्वा तथा क्रियते। पुनः अवायः यदा भवति, अवायः इत्युक्ते तस्य किञ्चित् केनचित् भाषणं सः भाषमाणः आसीत् तमिळ्भाषायां, तदानीं ज्ञातम् ओ अयं तमिळ् भाषते इत्यतः अयं दाक्षिणात्यः एव, तदानीं तस्य अवायः जायते। निश्चयः तथा। पुनः अवायः जातश्चेत् पुनः कालान्तरे कदाचित् पुनः दर्शनं जातं चेत् तद् स्मरणं यदा भवति तद् धारणा इति उच्यते। तादृशम् एते शब्दाः भवन्ति संस्कारः स्यात्। संस्कार तत्र धारणायाः पुनः भेदत्रयमस्ति। तत्र एकः संस्कारः वासना इति स्वीकृतम्। अनन्तरमेव स्मरणं जायते खलु, तथा तथा संस्कारः। ते शब्दाः जैनदर्शनेषु नूतनाः दृश्यन्ते, यथा अवायः इति प्रयुक्तः। एमे बहुत्र बहवः नूतनाः शब्दाः दृश्यन्ते, ये अस्माकं प्राचीनग्रन्थेषु अपि क्वापि न उपलभ्यन्ते। किम् एते क्वचित् व्यवहारे पतिता एव पूर्वं स्वीक्रियन्ते वा, या पाली इत्यादि भाषा भवन्ति तासु भाषासु गृहीता एव अत्र प्राकृतभाषायाम् आगमग्रन्थेषु एते शब्दाः सर्वे प्रयुक्ताः सन्ति। संस्कृतास्तु न भवन्ति। किन्तु इदानीं संस्कृतत्वेन व्यवहारः प्रायः तदनन्तरं संज्ञाशब्दः। अवायः ईहितविशेषनिर्णयः अवायः ईहितः इत्युक्ते परन्तु तेषां संस्कृतग्रन्थाः ये भवन्ति जैनदर्शनान्तर्गतः तत्र तु भवितुमर्हन्ति। तत्र सन्ति सन्ति तदेव। ते व्युत्पत्तिरपि उच्यते अवायः नाम एवं सर्वम् उच्यते, व्याकरणदिशा सर्वम् उच्यते। ईहितविशेषनिर्णयः अवायः, ईहितः ईहा विचारविषयः यः पदार्थविशेषः तस्यैव निर्णयः अवायः। अयं घटः, अयं सौवर्ण एव घटः इत्यादि रूपेण अथवा उत्पतन निपतन पक्षविक्षेपादिभिः वलाकैव इयम् इति ज्ञानं, तादृशं ज्ञानम् ईहा इति अवायः इति उच्यते। पुनः अवायः एव निश्चितवस्तुविषये अत्यन्त आदरवतः प्रमातुः चित्ते कञ्चित् कालं स्थिरीभवन् सन् धारणा इति उच्यते। यन्माहात्म्यात् प्रमातुश्चित्तं तत्पदार्थविषयकसंस्कारवासितं कालान्तरे च तत्पदार्थस्फुरणं जनयति, यथा सेवेयं वलाका या मया पूर्वाह्णे दृष्टा इति। अत्र एवं ज्ञातव्यम् उक्तमेव मया। पुनः श्रुतज्ञानं मतिज्ञानमाश्रित्य, इदानीं मतिज्ञानं श्रुतज्ञानं, मतिज्ञानम् उक्तं, श्रुतज्ञानं मतिज्ञानमाश्रित्य युक्तिः तर्कः अनुमानं शब्दार्थद्वारा यत् परोक्षपदार्थानां ज्ञानं जायते तत् श्रुतज्ञानम् इति उच्यते। यथा धूमं दृष्ट्वा अग्नेः, हस्तं दृष्ट्वा मनुष्यस्य, शास्त्रं पठित्वा तत्त्वस्य, शास्त्रं पठित्वा आत्मनः आत्मपरमात्मनः एवं इत्येवं रूपेण। श्रुतज्ञानं पुनः द्विविधं भवति, अङ्गप्रविष्टम् एवं अङ्गबाह्यम् इति। तत्र जैनागमेषु येषाम् उल्लेखः भवति तत् अङ्गप्रविष्टम् इति उच्यते। एवं जैनागमेषु येषाम् उल्लेखः नास्ति ते अङ्गबाह्याः इति उच्यन्ते। यथा दशवैकालिकसूत्रम्, उत्तराध्ययनसूत्रम् इत्यादिकं कालान्तरे तीर्थङ्करान् विहाय अन्यैः आचार्यैः यद् लिखितं तेषां ये ग्रन्थाः भवन्ति ते अङ्गबाह्याः इति उच्यन्ते। अङ्गम् इत्युक्ते आगम इति। इदानीम् अङ्गबाह्यं पुनः अङ्गप्रविष्टम् इत्युक्ते अङ्गप्रविष्टम् अङ्गबाह्यम् इत्युक्ते अङ्गप्रविष्टं यद् भवति आगमग्रन्थाः, तत्र आगमग्रन्थेषु महिलानाम् अध्ययने अधिकारः नास्ति, साध्वीनाम् अध्ययने अधिकारः नास्ति इत्यतः तासामपि कालान्तरे अध्ययनं भवतु आगमग्रन्थानाम् इत्युक्ते आगमग्रन्थानामेव सारः दशवैकालिक उत्तराध्ययन इत्यादि सूत्रेषु कृतमस्ति इत्यतः तद् अङ्गबाह्यम् इति उच्यते। श्वेताम्बरसम्प्रदाये अपि तथैव तेषाम् आगमग्रन्थ अध्ययनं नास्ति एव।
अध्ययनं कुर्वन्ति, किन्तु ये तीर्थङ्करैः केवलिभिः यद् लिखितमस्ति आगमग्रन्थाः, तेषाम् अध्ययनं तेषां नास्ति। दशवैकालिकादीनाम् अध्ययनं वर्तते। तादृशी व्यवस्था सर्वत्र अस्ति। वेदाध्ययनं विहाय स्तोत्राध्ययनम् इत्यादि। तथा पारमार्थिकं प्रत्यक्षम् उत्पत्तौ आत्ममात्रापेक्षं, पारमार्थिकं प्रत्यक्षं साम्व्यावहारिकप्रत्यक्षं पारमार्थिकं प्रत्यक्षम् इति उक्तं। पारमार्थिकं प्रत्यक्षम् तत्र आत्ममात्रापेक्षं भवति, इन्द्रियं मनः अनापेक्षितं। तच्च विकलसकलभेदेन द्विविधं भवति पारमार्थिकं प्रत्यक्षं। विकलम् अपूर्णं भवति, एवं सकलं पूर्णं भवति। तत्र अवधिज्ञानं मनःपर्ययज्ञानम् एवं केवलज्ञानम् इत्यत्र अवधिज्ञानं मनःपर्ययज्ञानं विकलं भवति, एवं केवलज्ञानं तु सकलं भवति। तत्र अवधिज्ञानं किं भवति इत्युक्ते सकलरूपी द्रव्यविषयकजातीयम् आत्ममात्रापेक्षं ज्ञानम् अवधिज्ञानं। सकलरूपी द्रव्यविषयकजातीयम् आत्ममात्रापेक्षं ज्ञानम् अवधिज्ञानम्। एतद् अवधिज्ञानं देवेषु एवं नारकप्राणिषु स्वाभाविकं भवति। मनुष्यैरपि अवधिज्ञानं प्राप्तुं शक्यते, किन्तु तत् स्वाभाविकं न भवति, तदर्थं प्रयत्नः विधेयः भवति। कर्मक्षयानन्तरम् एतद् ज्ञानावरणीयं कर्म यद् भवति, तत्र ज्ञानावरणीयकर्मस्य पुनः भेदाः भवन्ति। एतद् मति ज्ञानावरणीयकर्म, श्रुतं ज्ञानावरणीयकर्म एवं अवधिज्ञानावरणीयकर्म। यदा अवधिज्ञानावरणीयकर्मस्य क्षयोपशमः भवति, कर्मणः क्षयोपशमः भवति, तदानीम् एतद् अवधिज्ञानं मनुष्याणामपि जायते, तदर्थं प्रयत्नः विधेयः भवति। एतद् देवाः ये भवन्ति ते सप्तमनरकपर्यन्तम् अधः द्रष्टुं शक्नुवन्ति। तादृशम् अवधिज्ञानेन अधः सप्तमनरकपर्यन्तं द्रष्टुं शक्नुवन्ति। एवं तेषां यद् विमानं तेषां यद् यः रथः भवति, तत्रापि ध्वजदण्डः यद् भवति, तत्र दण्डे उपरि ध्वजः भवति, तावत्पर्यन्तं ते उपरि अपि द्रष्टुं शक्नुवन्ति। देवः स्वर्ग नरक इत्यादिकम् अङ्गीकुर्वन्ति। सर्वमस्ति। अतः तावत्पर्यन्तं ते अवधिज्ञानेन द्रष्टुं शक्नुवन्ति। तत् तेषां स्वाभाविकम्। अस्माभिः यदि अवधिज्ञानं प्राप्तं तर्हि अस्माभिरपि अस्माकमपि तादृशं दर्शनं भवति इति उच्यते। योगिनामेव अवधिज्ञानावरणीयकर्मणः यदा क्षयोपशमः भवति तदा अवधिज्ञानम् उत्पद्यते। एतद् ज्ञानमपि द्विविधं भवति, भवप्रत्ययम् एवं क्षयोपशमनिमित्तम् इति। इदं च भवप्रत्ययम् अवधिज्ञानं देवनारकाणां, क्षयोपशमनिमित्तम् अवधिज्ञानं तिर्यञ्च मनुष्यादीनां भवति। ज्ञानम् एतद् अवधि इति शब्देन व्यवह्रियते, यतोहि एतद् निश्चित अवधौ भवति। इत्युक्ते उक्तं खलु सप्तमनरकपर्यन्तमेव ते द्रष्टुं शक्नुवन्ति, एवम् उपरि ध्वजपताकायाः उपरि तावत्पर्यन्तं द्रष्टुं शक्नुवन्ति। अतः निश्चित अवधौ एव अस्य प्रत्यक्षं भवति, एतेषां प्रत्यक्षं भवति इत्यतः अवधिज्ञानमिति यस्य नाम। तर्हि द्वितीयं यत् ज्ञानम् अस्मदादीनां स्वाभाविकं तदपि अवधिज्ञानमेव खलु। वयमपि किञ्चित् दूरपर्यन्तमेव द्रष्टुं प्रभवामः, ततो अग्रे द्रष्टुं न प्रभवामः। किन्तु अत्र अवधि इत्यनेन तादृश अवधिः स्वीकृतं, सप्तमनरकपर्यन्तम् एवम् उपरि ध्वजपताकायाः उपरि सा अवधिः स्वीकृता, सः अवधिः स्वीकृतः। अवधेरपि अवधिरस्ति। एवं मनःपर्ययज्ञानम् इत्युक्ते मनोमात्रसाक्षात्कारी मनःपर्ययज्ञानं। वीर्यान्तराय एवं मनःपर्ययज्ञानावरण क्षयोपशमाद् आत्मनः परकीयमनस्सम्बन्धेन लब्धवृत्तिरूपयोगो मनःपर्ययः। तत्र अन्तरायकर्म यद् भवति, तत्र अन्तरायकर्मणि वीर्यान्तराय इति कर्म भवति। तद् वीर्यान्तरायकर्म किं भवति इत्युक्ते वीर्यान्तरायकर्मणः यदा आविर्भावः भवति तदानीम् अस्माकं सामर्थ्यं तु भवति, साधनं सर्वं भवति, किन्तु उत्साहः न भवति। उत्साहं नाशयति एतद् अन्तरायकर्म, वीर्यान्तरायकर्म उत्साहं नाशयति। अतः एतादृश वीर्यान्तरायकर्मणः एवं मनःपर्यय ज्ञानावरणीयकर्मणश्च यदा नाशः क्षयोपशमः भवति, नाशः इत्यपि न, क्षयोपशमः इत्युक्ते यद् इदानीम् अस्ति तस्य क्षयः, एवं यद् अनुदितमस्ति तस्य उपशमः इति यदा भवति तदानीम् एतद् मनःपर्ययज्ञानं जायते। इन्द्रियम् एवं मनसः साहाय्यं विनैव परकीयमनस्सु स्थितानां पदार्थानां स्पष्टबोधः अनेन मनःपर्ययज्ञानेन भवति। एतद् देवादीनामेव, इदमपि देवादीनामेव। तादृशम् अस्माभिरपि प्राप्तुं शक्यते।
किन्तु तदर्थम् अस्माकं एतद् मनःपर्यय ज्ञानावरणीयकर्मणः नाशः, पुनः अन्तराय एतद् वीर्यान्तरायकर्मणश्च नाशः अपेक्षितः, क्षयोपशमः अपेक्षितः। तथा पुनः एतद् ज्ञानमपि द्विविधं भवति, ऋजुमतिः विपुलमतिः इति। तत्र ऋजुमत्या घटमात्रं प्रत्यक्षीक्रियते, किन्तु विपुलमत्या तु पर्यायशतोपेतमपि घटं विषयीक्रियते। तस्य ये पर्यायाः आसन् भविष्यन्ति तेषां सर्वेषामपि एकस्मिन्नेव काले ज्ञानं भवति। तदेव मनःपर्यायः इत्यस्य शब्दार्थः कः इति, व्युत्पत्तिः कथं क्रियते? पर्यायः, मनःपर्यायः, पर्यायः इति न, पर्ययः, परिणमनं, पर्यायः इति श्रूयते। पर्ययः, मनःपर्ययः, मनःपर्ययः, पर्यायः इति न। पर्याय इत्यपि अत्र पदार्थः एकः वर्तते, द्रव्यगुणपर्यायः इति। पर्ययः, परिणमनं, हा, परिणामः। न पर्ययणं भवति इति पर्यायः इति मनःपर्यायः इति दृष्टं क्वचित्। पर्यायः इत्यपि इदानीम् अवायः अपायः इति शब्दद्वयमपि बहुत्र प्रयुक्तमस्ति। अपायः अवायः इति, इदानीं मया अवायः इति उक्तं खलु, तत्र तद्वदेव पर्याय इत्यपि शब्दः अस्ति, पर्याय पर्यय इति। हाँ, मनःपर्यय इति। बहुत्र पर्याय इत्यपि लिखितमस्ति बहुत्र ग्रन्थेषु। पर्याय इत्येव। इदानीं केवलज्ञानं, निखिलद्रव्यपर्यायसाक्षात्कारी ज्ञानं केवलज्ञानम्, एतच्च समग्रवस्तुविषयकत्वात् सकलम् इति उच्यते। तत्र विकलं सकलम् इति उक्तं खलु, एतत् केवलज्ञानं समग्रवस्तुविषयकत्वात् समग्रविषयाः अत्र विषयाः भवन्ति इति। एतच्च केवलज्ञानं घातिकर्मणां क्षये सत्येव जायते। तत्र अष्टविधकर्मसु विभागद्वयमस्ति, घातिकर्म अघातिकर्म इति। तत्र घातिकर्म इत्युक्ते ज्ञानावरणीयकर्म, दर्शनावरणीयकर्म, मोहनीयकर्म एवं अन्तरायकर्म, एतत् चतुष्टयं घातिकर्म इत्युच्यते। घातिकर्म कर्माणि किं कुर्वन्ति इत्युक्ते आत्मनः ज्ञानं, दर्शनम्, ऊर्जा, शक्ति इत्यादिकं आच्छादयन्ति। एवं अघातिकर्म इत्युक्ते आयुकर्म, नामकर्म, गोत्रं कर्म, वेदनीयं कर्म, एतत् चतुष्टयं भवति। तदानीम् एते अघातिकर्म इत्युक्ते आत्मनः शरीरस्य शारीरिक एवं मानसिक किं ये भावाः भवन्ति तान् आच्छादयन्ति। विक्षेपशक्तिः तथा। एवं केवलज्ञानं घातिकर्मणाम् आवरणशक्तिः, एतदेव विवक्षिते। घातिकर्मणां क्षये सत्येव जायते। तत्र तत्त्वार्थसूत्रे उक्तं यत् मोहक्षयात् ज्ञानदर्शनावरणान्तराय क्षयाच्च केवलम् इति। अतः एतदेव केवलज्ञानमेव यदा अस्माभिः प्राप्यते तदानीमेव सा अवस्था मोक्षावस्था इति उच्यते इति उक्त्वा विरमामि। हाँ? मोहनी मोह इत्युक्तं खलु, हाँ, अन्ते तस्य कः अर्थः उक्तः? मोहनीयं कर्म। मोह इत्यस्य मोहक्षयात् ज्ञानदर्शन आवरण अन्तराय क्षयाच्च इति उक्तं खलु। तत्र अष्टविधकर्मसु मोहनीयं कर्म यदस्ति तत् मोहशब्देन उच्यते। कः अर्थः स्वीकृतः इति? मोहशब्दस्य भ्रमः इत्यर्थः वर्तते। मिथ्याज्ञानम् इत्युच्यते वा? मिथ्याज्ञानमित्येव। स एव अर्थः स्वीकृतो वा अथवा स एव अर्थः स्वीकृतः। हाँ, निर्विकल्पक इत्युक्ते तस्य प्रमाणत्वं नास्ति। हाँ, न भवति। किं पुनः प्रमाणत्वं न भवति चेत्? प्रमाणत्वं इदानीं तेन किं प्रमाणं विहाय अन्यत् किमपि व्यवसायी न भवति इति नास्ति खलु।
निर्विकल्पकात् व्यवसायः भवितुमर्हति भवति, सविकल्पकमस्ति खलु निर्विकल्पकात् सविकल्पकं भवति खलु निर्विकल्पकात् सविकल्पकं भवति वा न वा सविकल्पकं प्रमाणम् अङ्गीक्रियते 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 तस्यैव प्रमाणत्वं सविकल्पकस्यैव प्रमाणत्वं न तु निर्विकल्पकस्य तस्य ज्ञानमित्यपि संज्ञा नास्ति दर्शनम् इत्येव निर्विकल्पकस्य अङ्गप्रविष्टे इत्युक्ते गुरुमुखात् अध्ययनं न भवति अनुचारणमात्रम् अत्र यथा उच्यते तथैव वेदानां गुरुमुखात् अध्ययनं नास्ति उच्चारणं तत् नास्ति यतोहि एतद् आगमग्रन्थानाम् आगमशास्त्राणाम् अध्ययनं तेषां गुरुमुखादेव भवति अस्माकं यथा वेदाध्ययनं भवति तद्वदेव तेषां ये उपाध्यायाः आचार्याः भवन्ति तेषां मुखादेव तत्रापि तेषां पर्यायादिकं दृष्ट्वा तेषाम् अवधि कियत् कालपर्यन्तं तैः एतत् साधुजीवनम् आचरितमस्ति तादृशं योग्यतादिकं दृष्ट्वा एव तेषां सामर्थ्यम् आयाति एतद् अध्ययनं कर्तुं पुनः अध्यापयितुं च इदानीं सामान्यतया 10 वर्षीयपर्यायः येषां भवति तेषां कृतेपि तस्य अध्ययनार्थं पुनः अध्यापनार्थम् अवकाशः नास्ति तत्र गणी एतत् पदवी भवन्ति अध्ययनं कर्तुं शक्यते तत्र हानिः नास्ति मन्ये तु अस्माकं यथा रीतिः अस्ति तथैव तत्र मुनि गणी पन्यास आचार्य उपाध्याय इत्येवं पदव्यः भवन्ति तत्र आगमग्रन्थानामपि क्रमः वर्तते कस्मिन् इत्युक्ते का पदवी प्राप्ता इत्युक्ते एका पदवी प्राप्ता चेत् एतेषाम् अध्ययनं पुनः उपरि गतं चेत् एतेषाम् अध्ययनम् इत्येवं कृत्वा आचार्य उपाध्यायपर्यन्तमपि सर्वेषाम् आगमग्रन्थानाम् अध्ययनं समाप्यते हाँ वीर्यान्तराय कर्म इति वीर्यान्तराय किम् उदाहरणम् इत्युक्ते इदानीम् अस्माकमेव भवति खलु सर्वमपि कस्यचित् सविधे किं भवति साधनम् अस्ति यद्यत् सौकर्यम् अध्ययनार्थम् अपेक्षितं तादृशं सर्वम् अस्ति गुरोः सान्निध्यमपि अस्ति पुस्तकादिकं सर्वम् अस्ति तदानीमपि तस्य उत्साहः न भवति प्रवृत्तिः न भवति तत्र किं कारणम् इत्युक्ते एतद् वीर्यान्तराय कर्म एव वीर्यान्तराय कर्मणः तत्र आविर्भावः अस्ति इत्यतः एव तस्य अध्ययने प्रवृत्तिर्न भवति तत्र ज्ञानावरणीयं कर्म इत्युक्ते खलु कर्मणः ज्ञानावारकत्वं कथम् इत्युक्ते अस्माभिः एतद् पाप पुण्यपाप इत्यादिकं पापम् इति उच्यते खलु पापः तदेव एतैः कर्म इति उच्यते तदेव साक्षात् आवृणोति उत किञ्चित् द्वारीकृत्य इति द्वारीकृत्यैव द्वारीकृत्यैव अथवा कर्मशब्देन अदृष्टम् अज्ञानमित्यपि स्वीक्रियते खलु अज्ञानमिति किञ्चित् उक्तं किल अज्ञानमपि कर्मस्वरूपमेव खलु किं तदेव कर्ममित्युक्ते तत्रापि महान् एतेषां भेदाः इत्युक्ते 300-400 भेदाः प्रदर्शिताः सन्ति तत्सर्वं वक्तुमेव समयः न भवति बहु अधिकमस्ति किञ्चित् द्वारं भवति वा न वा इति यतोहि इदानीम् अज्ञानमिति वा उच्यताम् अथवा कर्म इति वा उच्यतां तत् किं न्यायमतानुसारम् अधर्मः पापम् इति वक्तव्यम् अतीन्द्रियगुणः सः आवृणोति इत्युक्तौ विक्षेपं जनयित्वा आवृणोति विक्षेपजननद्वारा आवरणम् एवं खलु एवम् आवरणम् इत्युक्ते यथा वेदान्ते उच्यते तथैव वा तत्र यत् तत्त्वमस्ति तन्न प्रतीयते तन्न प्रतीयते इति तत्र किञ्चित् प्रतीत्युत्पत्तौ प्रतिबन्धं करोति तदेव तत्र विक्षेपः आवरणमिति पृथक् अस्ति एवम् अत्रापि तथैव वा अन्यथा दर्शयति इति तु विक्षेपः विद्यमानं न प्रकाशयति इति आवरणम् उच्यते इदानीं लोके तु तथा नास्ति इदानीं पश्यतु अत्र भित्तेः अपरस्मिन् पार्श्वे विद्यमानं वस्तु न दृश्यते
कुतः इत्युक्ते आवरणमात्रम्। आवरणं वर्तते। तत्र तर्हि मध्ये किमपि अस्ति अस्ति इति अस्ति तथा अङ्गीक्रियते न वा? तत्र एतैः सप्ततत्त्वानि उच्यन्ते। जीव अजीव आश्रव बन्ध पुनः निर्जरा पुनः मोक्षः इति। तत्र आश्रव इति यदुच्यते, इदानीं किं भवति इत्युक्ते एतैः पुद्गलम् इति किञ्चित् द्रव्यं स्वीक्रियते। तादृशपुद्गलद्रव्यं यदस्ति तद् जडमस्ति, अतः तस्य जीवे प्रवेशः न सम्भवति। अतः तस्य एतेषां मते काय मनः एवं वाचि एतत् त्रिषु अपि क्रिया भवति। अतः सा क्रिया यद् भवति तद् जीवे एतद् कर्माणि प्रवेशयति, तदा आश्रव इति उच्यते। जीवे कर्माणि प्रवेशयति। कः प्रवेशयति? एतत् क्रिया एषा क्रिया एषा क्रिया कर्माणि प्रवेशयति इत्युक्ते तदेव पुण्यं पापं वा? पुद्गलस्य साक्षात् सम्बन्धः न भवति। अस्ति खलु? अस्ति अस्ति अस्ति, धर्माधर्मशब्दप्रयोगः अस्ति। कर्म इत्येव उक्तं खलु? कर्म इत्येव, धर्माधर्म इत्यपि अस्ति। जैनदर्शने प्रत्यक्षविचारः इति विषयमधिकृत्य हितेशभट्टेन सम्यक् प्रतिपादितं। तस्मै साधुवादाः। अधुना आचार्याः सन्दीपशर्मवर्याः स्वीयविचारान् अत्र प्रतिपादयन्ति। तेभ्यः स्वागतम्। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमस्सभायै। अत्र उपस्थितान् अस्मद्गुरुकल्पान् श्री हुल्ला महोदयान् सादरं प्रणिपत्य सभाध्यक्षांश्च अभिवन्द्य अन्यांश्च विदुषः सादरं नत्वा इन्द्रियाणाम् अत्र इन्द्रियपरीक्षा इति कश्चित् विषयः प्रदत्तः अस्ति। तं विषयम् आधारीकृत्य किञ्चित् वक्तुमिच्छामि। मया इन्द्रियपरीक्षा इति मनसि निधाय बहुत्र तत्र दर्शनं कृतं। तत्र आरम्भे प्रत्यक्षसूत्रेपि भावविचाराः सन्ति, भाष्ये वार्तिके च वर्तन्ते। अग्रे गत्वा परीक्षाकालेपि भावविषयाः तत्र भाष्येषु प्रसृताः सन्ति। अतः कञ्चन क्रमं विहाय, भाष्यग्रन्थेषु विद्यमानं क्रमं विहाय तत्र विकीर्णान् मणिकणान् आदाय किञ्चित् वक्तुम् इच्छामि। तत्र कश्चित् विषयः अग्रे वा भवतु पृष्ठे वा भवतु, यथा भवेत् तथा यथा स्मृति वदामि। एवं वर्तते, न्यायदर्शने षड् इन्द्रियाणि सन्ति। पञ्च बहिरिन्द्रियाणि, चक्षुः त्वक् श्रोत्रम् इति रीत्या पञ्च बहिरिन्द्रियाणि, एकं मनः षष्ठं, तच्च आभ्यन्तरम् इन्द्रियमित्युच्यते। बहिरिन्द्रियाणि यानि सन्ति तानि भौतिकानि सन्ति। घ्राणरसन चक्षुस्त्वक्श्रोत्राणि इन्द्रियाणि भूतेभ्यः इति सूत्रम्। अतः इमानि पञ्च भौतिकानि इन्द्रियाणि सन्ति। तत्र एतेषु इन्द्रियेषु अपि पृथक् पृथक् स्वभावः, विषयाश्च नियताः पृथक् पृथगेव भवन्ति। तस्मात् प्रतिनीतग्राह्याणि इन्द्रियाणि इति व्यवहारः वर्तते। चक्षुः रूपं रूपवद्द्रव्यं गृह्णाति,
त्वगिन्द्रियं स्पर्शं स्पर्शवच्च द्रव्यं गृह्णाति, घ्राणं गन्धं इति रीत्या तस्य तस्य इन्द्रियस्य नियताः विषयाः। पुनः विषयग्रहणस्य या रीतिः सापि ईषद्विलक्षणा। गन्धः विषयः घ्राणेन्द्रियेण गृह्यते। कदा गृह्यते इत्युक्तौ यदा गन्धस्य आश्रयः किमुच्यते, घ्राणेन्द्रियस्य आश्रयेण सह सम्बध्यते, तदैव तेन इन्द्रियेण विषयः गृह्यते। यदा शब्दः श्रोत्रेन्द्रियं प्रविशति अथवा श्रोत्रेन्द्रियेण सह सम्बध्यते, तदैव श्रोत्रेन्द्रियेण शब्दः गृह्यते, नान्यथा। किन्तु एवमेव सर्वेषां नास्ति। चक्षुरिन्द्रियस्य अन्यः स्वभावः। चक्षुरिन्द्रियं विषयदेशं गत्वा विषयं प्राप्य तम् अर्थं प्रकाशयति। सन्निकर्षस्तु सर्वेषां समानः वर्तते, सन्निकर्षस्तु अपेक्षते, किन्तु विषयग्रहणस्य ईषद् रीतिः सा भिद्यते। अत्र अस्मिन् सन्दर्भे चक्षुरिन्द्रियविषये बहुत्र विषयाः उपलब्धाः, अतः तद्विषये किञ्चित् अत्र अहं वक्तुम् इच्छामि। घ्राणेन्द्रियं स्वाश्रय घ्राणेन्द्रियं स्वाश्रय संयुक्तं यद्वस्तु वर्तते द्रव्यं तद्गतद् गन्धं गृह्णाति इति। एवं साक्षात् इन्द्रियेण सह द्रव्यस्य संयोगः, साक्षात् इन्द्रियेण सह स्वाश्रयेण सह सम्बन्धः अपेक्षते, तो इन्द्रियेण एव साकं सम्बन्धः इति वक्तुं शक्यते। गन्धस्य न, गन्धवद्वस्तुनः एवमस्ति। घ्राणेन्द्रियस्य द्रव्यग्राहकत्वमेव नास्ति, द्रव्यग्राहकत्वं मास्तु, संयोग द्रव्यग्राहकत्वमेव वर्तते, गुणग्राहकत्वमेव, एवं गुणादिग्राहकत्वम्। एवं अतः घ्राणाश्रयेण संयुक्तं यद्वस्तु तद्गतगन्धं गृह्णाति इति। घ्राणाश्रयेण सह संयोग एव नास्ति खलु। इदानीं तदेव उक्तं खलु भवद्भिः। मया उक्तं गन्धवद् द्रव्यं यदा घ्राणेन्द्रियस्य आश्रयः तद्देशम् आगच्छति, तत्रैव प्रश्नः, तत्रैव जिज्ञासा। घ्राणेन्द्रियस्य आश्रयः इत्युक्तं खलु। घ्राणेन्द्रियमिति द्रव्यमेव खलु, अतः तस्य स्वतः घ्राणेन्द्रियस्यैव तेन द्रव्यान्तरेण संयोगः भवितुं नार्हति वा, तत् पर्याप्तं न भवति वा। घ्राणेन्द्रियस्य यत् आश्रयीभूतं तस्य पुनः गन्धवता द्रव्येण संयोगः इति तावत् दूरं गन्तव्यं वा इति। घ्राणस्यैव साक्षात् तेन द्रव्येण संयोगः एवं घ्राणस्य तेन द्रव्येण सह साक्षात् संयोगः नाम आश्रयं द्वारीकृत्य संयोगः अपेक्षते इति, तथा तु मम नास्ति। कथम् इन्द्रियस्य द्रव्यत्वात् साक्षात् द्रव्येण सह संयोगः भवितुमर्हति भवति। नाम संयोगः संयुक्तसमवायः संयुक्तसमवेतसमवायः, तेषु संयोगस्तावत् घ्राणेन्द्रियस्य कृते अकिञ्चित्करः, नाम प्रत्यक्षजनने प्रयोजको न भवति। यतोहि गन्धस्य गन्धत्वस्य च प्रत्यक्षाश्रयेण साकं संयोगस्तु अपेक्षते। न तन्न तद् ज्ञातं मया। द्रव्यस्य प्रत्यक्षं न जननीयं, तत्र तात्पर्यम्। अतः गन्धस्य गन्धत्वस्य च प्रत्यक्षं जननीयम् इति कृत्वा साक्षात् घ्राणेन्द्रियेण संयुक्तं द्रव्यं तत्समवेता गन्धः तत्समवेतं गन्धत्वं तावता अलं भवति। तत्र कथनस्य तात्पर्यं किम् इत्युक्तौ तेन विषयेण एतद्देशपर्यन्तम् आगन्तव्यं। यथा चक्षुषः प्राप्यकारित्वं बहिर्गमनम् अस्ति, विषयः अत्र आगच्छति। एवम् एवं घ्राणेन्द्रियपर्यन्तमेव वस्तुतः एवं तावत्पर्यन्तमेव आगन्तव्यम्। अत्र अन्योपि विषयः आदौ वक्तव्यः। अस्माकं सन्निकर्षद्वारा प्रत्यक्षोपलब्धिर्जायते इति वर्तते। तत्र यथा इन्द्रियलक्षणमपि वर्तते, शब्देतरोद्भूतविशेषगुणानाश्रयत्वे सति ज्ञानकारणमनस्संयोगाश्रयत्वम् इति। तत्र ज्ञानकारणं मनस्संयोगः
स च मनस्संयोगः आत्मना सह वर्तते, मनस्संयोगः इन्द्रियणा सह वर्तते, आत्मा मनसा संयुज्यते, मनः इन्द्रियेण इन्द्रियमर्थेन इति या तत्र व्यवस्था वर्तते सा क्लुप्ता व्यवस्था अत्र ज्ञातव्या। यतोहि तान् बिन्दून् अहं कदाचित् मध्ये स्पृशामि। मनः यदा इन्द्रियेण सह सम्बध्यते तदा एव इन्द्रियेण ज्ञानं जायते, अन्यथा तु ज्ञानं न जायते। यदा तु नाम इन्द्रियाणां विषयैः साकं सम्बन्धाः भवन्ति, चक्षुः उद्घाटितं भवति, तदापि ज्ञानं बहुधा न जायते। श्रोत्रेन्द्रियं भवत्येव, किन्तु शब्दाः अत्र उद्भवन्ति एव, तथापि तत्र प्रत्यक्षं शब्दस्य न जायते। तत्र मनसः मध्ये कारणत्वं स्वीक्रियते। यदा मनः येन इन्द्रियेण सम्बध्यते तदा तेन इन्द्रियेण प्रत्यक्षं जायते इति एका व्यवस्था। एवञ्च मनसः अपि मध्ये कारणत्वं वर्तते। अत्र भाष्ये एकः विषयः मध्ये आगतः, पञ्च खलु इन्द्रियाणि उक्तानि। इदानीं चक्षुरिन्द्रियं किम् इत्युक्तौ कृष्णताराग्रवर्ती किञ्चित् इन्द्रियम्। अत्र कृष्णसार इति पदं प्रयुक्तं। मया आदौ कृष्णसार इति पदस्य अन्यत्र शक्तिः गृहीता आसीत्। कृष्णसारस्तु चरति मृगो यत्र स्वभावतः। तर्हि अत्र कृष्णसार इत्युक्तौ किं कोशादयः दृष्टाः, किन्तु एकेव अर्थः सर्वत्र वर्तते। किन्तु भाष्ये तु कृष्णसार इत्युक्तौ कृष्णतारा इत्यर्थे शब्दः प्रयुक्तः। न, कृष्णसारः, कृष्णसारं चक्षुः, कृष्णसारमेव चक्षुः इति एकः पूर्वपक्षः। कृष्णसारशब्दस्तु मृगे अन्यत्र रूढः वर्तते। एवं कृष्णताराग्रवर्ती इत्येव पाठः। एवम् अत्र एवं वर्तते, गोलकद्वयं दृश्यते, द्वाभ्यामपि चक्षुर्भ्यां नाम समानं विषयस्य ग्रहणं भवति। अत्र ईषद्विवेकः कर्तव्यो भवति। यदा कस्यचित् एकं चक्षुः पिहितं भवति तदा तस्य ज्ञानम् अल्पं भवति। अल्पं नाम विषयग्रहणे ईषद् व्यत्यासो भवति। यदा तु उभयं चक्षुः भवति तदा विषयग्रहणं सम्यक् भवति। तर्हि किमत्र उभयत्र पृथक् पृथक् चक्षुद्वयम् इन्द्रियद्वयमस्ति वा, एकमेव इन्द्रियमस्ति वा इति एकः विषयः वार्तिककारैः टीकाकारैश्च स्पृष्टः। यदि एकमेव इन्द्रियम् इति ब्रूमः तदा ईषत् अनुपत्तिरस्ति। यतोहि अत्रापि चक्षुः स्वीकर्तव्यम्, अत्रापि चक्षुः इति स्वीकर्तव्यम्। मनस्तावत् एकम् अणुः वर्तते, तच्च युगपद्वाभ्यां सम्बद्धं न अर्हति। यदा एकेन सम्बध्येत तदा अपरेण ग्रहणं न स्यात्। युगपद्ग्रहणं सम्बन्धो न भवितुमर्हति। यदा एकेन सम्बध्येत तदा अपरेण सम्बन्धो न स्यात्। तर्हि अन्येन इन्द्रियेण नाम अन्येन गोलकेन वा किं वक्तव्यं, प्रत्यक्षं न स्यात्। अस्मात् भागात् प्रत्यक्षं न स्यात्। जायते प्रत्यक्षं युगपदेव। युगपत् नाम कारणसामग्र्यां मया योगपद्यमुच्यते, न तु ज्ञाने। तर्हि अवश्यं सम्बन्धोऽपि वाच्यः। यदि मनसः उभाभ्यां सह सम्बन्धः उच्यते एकदा एव, तर्हि मनसः अणुत्वहानिः, सा सिद्धान्तः भज्यते। यदि एकेनैव सम्बन्धः उच्यते तदा अपरेण इन्द्रियेण प्रत्यक्षं न स्यात्। अथवा किं स्यात्, यः एकेनैव चक्षुषा पश्यति तस्मात् अस्य अविशेषः स्यात्। अथवा सजातीयं ज्ञानद्वयं स्यात् युगपत्। सोऽपि सिद्धान्तः भज्येत। युगपत् ज्ञानानुत्पत्तिः स्वीक्रियते, युगपत् ज्ञानद्वयम् एकदा नोत्पद्यते, तस्य सिद्धान्तस्य वा हानिः, मनसः अणुत्वसिद्धान्तस्य हानिः। द्वित्वे इति अन्यः आक्षेपः। यदि द्वित्वं स्वीक्रियते इन्द्रियस्य, तदानीं युगपत् यदा तत्र चक्षुभ्यां पश्यति तदानीं सजातीय चाक्षुषद्वयं स्यादिति। तत्र इन्द्रियद्वयस्य कारणता इति वक्तुं शक्यते। तत्रैव मनः उभाभ्याम् इन्द्रियाभ्यां
साकम् एकदा संयुनक्ति वा सा एका आपत्तिः अस्ति, एवम् आपत्तिः कथञ्चित् एवं परिहर्तुं शक्यते इति। न तथा न एकं चक्षुः यत्र चक्षुर्द्वयमपि एकं ज्ञानं जनयति, न न यदि एकं चक्षुः अपि जनयति, वैलक्षण्यम् अस्ति तत्र ज्ञाने, फले वैलक्षण्यम् अस्ति, तथा वक्तुं शक्येत। किन्तु वैलक्षण्यम् अपेक्षितमस्ति। वैलक्षण्यम् अपेक्षितमस्ति। इदानीम् एकेनापि चक्षुषा यः पश्यति, एवं अर्धेन चक्षुषा यः पश्यति, एवं एवं भवति दस्यवत् कुर्वन्ति प्रातःकाले आरभ्य सायं पर्यन्तम् एकचक्षुषः पिधानं कुर्वन्ति, पुनः रात्रौ तु अधिकदृष्ट्यापि तत्र अन्यचक्षुषा दर्शनं कुर्वन्ति इति वैज्ञानिकाः अपि तथा वदन्ति। तत्रापि किं कारणं? नाम कथं प्रातःकालादारभ्य सायंकालं पर्यन्तम् एकस्य चक्षुषा तत्र किं क्रियते? पिधानं क्रियते। तैः क्रियते क्रियते रात्रौ तु अधिकदर्शनाय। एवं एवं दिवा एकेन चक्षुषा पश्यन्ति, रात्रौ अन्ये चक्षुषा भवतु, किन्तु इदं प्रकृतविषयं न स्पृशति। आशयः कः तर्हि इदानीं का व्यवस्था अत्र वर्तते? तर्हि मनसः सम्बन्धः एव मास्तु इति एकः पक्षः, इन्द्रियस्य मनसा सम्बन्धः एव मास्तु। यदि एवं स्यात् तर्हि इन्द्रियस्य करणत्वहानिः भवति। इन्द्रियाणां करणत्वम् इष्यते, किन्तु करणं निरधिष्ठानकं न कार्यं करोति। नाम कथं वर्तते? आत्मा मनसा संयुज्यते, मनः इन्द्रियेण, चेतनसम्बन्धः तस्य अपेक्षते। चेतनसम्बन्धस्तु यथा आत्मनः विभुत्वात् सर्वदैव सम्बन्धः, सः सम्बन्धः अत्र अप्रयोजकः। सम्बन्धः कथमपेक्षते? मनोद्वारकः सम्बन्धः अत्र अपेक्षते। यदि मनस्सम्बन्धं विना इन्द्रियस्य ज्ञानजनकत्वं, तर्हि तस्य करणत्वहानिः स्यात्। निरधिष्ठानकस्य करणस्य क्वापि अदर्शनात्। अन्यच्च किमस्ति? यतः प्राक् आत्मनः इन्द्रियादिभ्यः पृथग्भावः सर्वोपि साधितः वर्तते, तत्र अन्या चर्चा जाता अस्ति। तस्मात् आत्मेन्द्रियाध्यधिष्ठाता आत्मा इन्द्रियाध्यधिष्ठाता इति साधितमेव अस्ति। प्रायः इदानीं करणानाम् अधिष्ठाता इत्यनेन, अधिष्ठानम् इत्यनेन वा कश्चित् प्रेरकः चेतनः अपेक्षते। तदेव कर्ता एव खलु स्वीक्रियते अत्र एवं। तथैव अत्रापि आत्मा एव खलु भवेत्। न भवेत् खलु, मनस्सम्बन्धो नास्ति। मास्तु, तावतापि इन्द्रियसम्बन्धः अस्ति इति कृत्वा तत्तु उक्तं मया। आत्मा विभुः, सर्वमूर्तद्रव्य संयोगित्वं विभुत्वं, तर्हि आत्मनः इन्द्रियेण सह यः संयोगः स तु सार्वधिकः। न, इदानीं कर्तुः अपि संयोगः बहुत्र भवितुमर्हति, किन्तु यदा परशुना सह संयोगो भवति, परशुना सह संयोगः यदा भवति, तादृशसंयोगविशेषेणैव खलु तत्र परशुना किञ्चित् कार्यं जायते, परशोः करणत्वमपि सिद्ध्यति। सत्यम् एवं। तथैव प्रकृतेपि जातम्। इदानीम् आत्मनः विभुत्वेपि तत्र सर्वैः सह संयोगः अस्ति चेदपि यत्र संयोगो वर्तते, नाम चक्षुरादिभ्यः सह यत्र संयोगः, यः संयोगः, तेन तत्र कार्यं जायते इति कृत्वा कथं तत् सर्वैः सह संयोगः? कथं चक्षुरादिभिः संयोगः सर्वदा अस्ति। अस्तु, नाम मध्ये आश्रयम् आनयन्ति। किञ्चित् वक्तव्यं तद्वत् अत्र इन्द्रियं, चक्षुरादि इन्द्रियं परशुस्थाने अस्ति, आत्मसंयोगः सर्वदा अस्ति। तर्हि कथं किञ्चित् अन्यत् सामग्र्यन्तरं तत्र नास्ति इति कृत्वा कार्यं न जायते। तदेव सामग्र्यन्तरं किम्? अन्यदपि वक्तुं शक्यते खलु, मनः एव वक्तव्यम्। अन्यत् किम् आचार्य? किं तत्? उदाहरणार्थं अत्र प्रकृते किम् एकं वदन्तु। आश्रयेण सह सम्बन्धः एकः वक्तव्यः, सोऽपि सर्वदा वर्तते, तस्य पुनः अपेक्षा अपि नास्ति, यतोहि साक्षात् सम्बन्धो भवितुमर्हति। न, विषयेण सह सम्बन्धः अपि अपेक्षते किल। तथापि व्यभिचारः विषयसम्बन्धे सत्यपि विषयसम्बन्धे ज्ञानं न जायते इत्यतः एव खलु मनस्संयोगस्य कारणत्वं स्वीकृतम्। अतः मध्ये किञ्चित् तादृशं कनेक्षन् इत्यस्य व्यवधान चिन्तितमासीत्। तत्र अधिष्ठानं किञ्चित् अपेक्षते इत्युक्तम्। अधिष्ठानम् आत्मा एव भवितुम् अर्हति वा इति? आत्मा एव अधिष्ठानम्, आत्मा एव,
किन्तु द्वारमपेक्षते। साक्षात् आत्मसम्बन्धः अप्रयोजकः साक्षादात्मसम्बन्धः अप्रयोजकः अप्रयोजकः साक्षात् आत्मसम्बन्धः एवं एवञ्च सम्बन्धविशेषः वक्तव्यः। सम्बन्धविशेषः न किञ्चित् द्वारीकृत्य भवता सम्बन्धवाच्यः नाम कथमस्ति अस्ति यस्मिन् सम्बन्धे सति ज्ञानोत्पत्तिर्जायते असति च न जायते तादृशः सम्बन्धः भवद्भिर्वाच्यः तस्मात् साधारणः सम्बन्धः वक्तव्यः, एषः आत्मसम्बन्धः साधारणः अस्ति। अन्यान् सम्बन्धानादाय अन्वये व्यतिरेको उपपादयितुं न शक्यते। तस्मात् यदि मनस्सम्बन्धं विना ज्ञानोत्पत्तिः तर्हि एतेषां करणत्वहानिः स्यात् इति आक्षेपः। तत्र समाधानम् इत्थं भाष्यकारैः वार्तिकैश्च उक्तं। तत्र सूत्रमपि एकं वर्तते, अहं सूत्रं कदाचित् न स्मरिष्यामि। तत्र यथा कश्चिदेकः दण्डः मध्ये कश्चित् वृक्षः वर्तते, एकः दण्डः अत्रापि तत्र वृक्षस्य पृष्ठतः सम्बद्धः वर्तते, तस्य कश्चित् भागः अत्रापि दृश्यते अत्रापि दृश्यते। तद्वत् अत्र नासास्थी वर्तते, नासास्थनः अत्र मध्ये व्यवधानं, चक्षुरिन्द्रियं तु एकमेव अत्र तत्र च वर्तते। एवञ्च तस्य यौ अन्तभागो वर्तेते तौ एव कृष्णतारायाः अग्रभागे वर्ततः भवतः, न तु यत् सर्वांशेन चक्षुरिन्द्रियं कृष्णताराग्रवर्ति। तस्य अधिष्ठानम् इदमपि एकस्यैव अधिष्ठानं द्वयम् अन्तभागौ अत्र वर्तेते, इतः एव तस्य प्रसरणं भवति इति। तस्मात् यत्र क्वचित् मनसः सम्बन्धो भवति चेदपि, नाम अत्र मनस्सम्बन्धो भवति चेदपि एतेन सह मनस्सम्बन्धः अस्ति एव, एकदेशेन सम्बन्धो अस्ति चेदपि मनस्सम्बन्धः उपपद्यते, तस्मात् करणत्वम् उपपद्यते। एवञ्च एकमेव चक्षुर्वर्तते, एकेनैव चक्षुषा तत्र ज्ञानोत्पत्तिर्जायते। विशेषस्य अत्र उपपादयितुं शक्यते। इदानीं यत्र यस्य किमुच्यते चक्षुषः व्याहतिर्वर्तते, तस्य अस्य च विशेषोऽपि उपपादयितुं शक्यते इति एकः विषयः अत्र प्राप्तः। अपरः विषयः अत्र बौद्धानां मतमस्ति कृष्णताराग्रवर्ति इदानीं किं भवति? चक्षुरिन्द्रियस्य स्थानं कृष्णताराग्रम् अग्रभागः इति। अग्रभागोऽपि तद् अग्रभागः इत्युक्ते नाम एकमेव, इतः एतावत्पर्यन्तम् एकमेव खलु चक्षुः वक्तव्यं भवता। तेजोद्रव्यं नासिकास्थिनः मध्ये व्यवधानमस्ति इत्युक्तं। यथा मया उक्तं, यथा कश्चित् वृक्षः अग्रवर्ती इति वदामः, इदानीं भवदुक्तरीत्या कृष्णतारा पृष्ठवर्ती इति जातं। न, तथा नास्ति। मया उक्तं कृष्णताराग्रवर्ती इत्यस्य कः आशयः? तस्य कश्चित् अन्तभागः एव अत्र वर्तते, न तु सर्वांशेन कृष्णताराग्रवर्ती। यदि सर्वांशेन कृष्णताराग्रवर्ती किम् एकमेव चक्षुरिन्द्रियम् उभयत्र व्याप्य तिष्ठति इत्येव आगतं। तथा सति तस्य अतीन्द्रियत्वम् अनन्तरं तस्य उत्भूतरूपं नास्ति इत्यादि एवं तद् उपपादयिष्यते, अचिरादेव उपपादयिष्यते। इदानीम् एकम् अस्ति चेदपि अयं प्रश्नः कर्तव्यः, उभयत्र इन्द्रियद्वयमस्ति चेदपि अयं प्रश्नः कर्तव्यः। अपरः विषयः न तथा न। यस्य रूपं भवद्भिर्दृश्यते तदत्र चक्षु इन्द्रियं नास्ति एव। सिद्धान्ते अनुद्भूतरूपवद् भवति चक्षुरिन्द्रियम्, अतः रूपवत् तद्द्रव्यं न चक्षुरिन्द्रियम्। एवं पुनः बौद्धानां पक्षः कृष्णतारा वर्तते, तस्याः सत्त्वे एव प्रत्यक्षं जायते,
कृष्णतारायाः उपहतिर्भवति चेत् प्रत्यक्षं न जायते। अतः अन्वयव्यतिरेकाभ्यां कृष्णतारा एव चक्षुः। तैजसं द्रव्यं किञ्चित् चक्षुः इति ते अत्र न वदन्ति। नाम तेषां मते भौतिकमेव न भवति इदं, बौद्धानां मते एतादृशं किञ्चित् मतमस्ति। तर्हि कथम् इदं कृष्णतारा विषयं गृह्णाति? विशेषः दृश्यते खलु। नाम समीपवर्ती वस्तु स्फुटं दृश्यते, यद्वस्तु दूरमस्ति तद् अस्फुटं दृश्यते, सा काचित् व्यवस्था उपपादनीया। यदा कृष्णतारा एव चक्षुर्भवति चेत् सा स्थितिः उभयत्र समाना भवति। यथा केमेरा भवति, केमेरा इत्यस्य पुरस्ताद् विषयाः भवन्ति, सर्वेपि पुरस्तादेव भवन्ति इत्युक्तौ तत्र तैः एवमुच्यते यः तस्य विषयो भवति तस्य प्रत्यक्षं जायते। तर्हि पुनः प्रश्नः, तस्य विषयो भवति नाम कः भवति इत्युक्तौ सन्निकर्षः विप्रकर्षश्च तत्र हेतुर्वाच्यः। यस्य कृष्णतारया सन्निकर्षः सः तस्य विषयः, यस्य च विप्रकर्षः सः तस्य विषयो न भवति इति काचित् व्यवस्था तैरुच्यते। तत् वार्तिककारैः इदानीं तर्हि पूर्वपक्षे सन्निकर्षं विना प्रत्यक्षं भवति इति वा? एवं सन्निकर्षं विना प्रत्यक्षं। सन्निकर्षं विना प्रत्यक्षं भवति, इन्द्रियं तु भौतिकमिति। भौतिकं न वदन्ति ते। भौतिकं न न एषः पूर्वपक्षः बौद्धानां वा साङ्ख्यानां वा? साङ्ख्यानामपि तथैव पक्षः अस्ति। सः अन्यो वा? सः अन्यः। एषः अन्यः। नाम अभौतिकत्वं इति पक्षस्तु उभयोरपि वर्तते, उपस्थापनस्य रीतिः भिन्ना वर्तते। एते तु कृष्णतारा एव चक्षुः इति कृत्वा इत्थं वदन्ति। अत्र भाष्ये वार्तिके च कश्चित् अत्र सन्निकर्षशब्देन किञ्चित् न चिन्तितमस्ति। मया एवं चिन्तनं कृतम्। यदि सम्यक् अस्ति चेत् गुरवः किमुच्यते नास्ति चेत् शोधयन्तु इति। सन्निकर्षः यः शब्दः वर्तते, सन्निकर्षः मध्ये अन्तरालं विना उपपादयितुं न शक्यते। एतेन सह सन्निकर्षः अस्ति, नाम किञ्चित् वस्तु चक्षुरिन्द्रियस्य विषयः इत्युक्तौ विषयः नाम सन्निकर्षः वर्तते। तर्हि मध्ये किञ्चित् अन्तरालं, तत्र च तेन सह तस्य सम्बन्धश्चेत् तत्र भवता किमुच्यते, यथा अस्माभिः परम्परासम्बन्धः उच्यन्ते अन्यत्र, दूरत्वं सामीप्यं यथा प्रतिपाद्यते, तत्र मूर्तसंयोगानादाय अस्माभिः दूरत्वं सामीप्यं वा प्रतिपाद्यते। तद्वदेव अत्रापि किञ्चित् कल्पयित्वा भवता सन्निकर्षव्यवस्था उपपादनीया। कञ्चन संयोगमादाय सा व्यवस्था उपपादनीया। तर्हि संयोगं विना सन्निकर्षः विप्रकर्षश्च उपपादयितुं न शक्यते। यत्र संयोगो नास्ति सः विप्रकृष्टः, यत्र संयोगः अस्ति सः सन्निकृष्टः इति रीत्या काचित् व्यवस्था उपपादनीया। तर्हि मध्ये भवता कश्चित् सम्बन्धः इन्द्रियस्य तेन सह उपपादनीयः, अन्यथा सम्बन्धं विना तु प्रत्यक्षमेव न भवितुम् अर्हति। अतः एव सिद्धान्ते षोडः सन्निकर्षः मध्ये आनीतः। तत्र चक्षुषः रश्मिवत्वं सम्पाद्य तस्य साक्षात् विषयेण सह सम्बन्धः सम्पादितः। तस्मात् सन्निकर्षं विना इदं न सम्पादयितुं, विषयस्य सन्निकर्षः विषयस्य विप्रकर्षः उपपादयितुं न शक्यते। यदि सन्निकर्षः तर्हि तस्य भौतिकत्वम् इन्द्रियस्य अवश्यं स्वीकर्तव्यम्। अन्योपि तत्र विचारः वर्तते। इतः परम् ईषत् साङ्ख्यमतम् उपवादयामि। साङ्ख्याः अपि किं वदन्ति? बौद्धानां काचित् अन्या व्यवस्था वर्तते। तेषां क्षणभङ्गवादः इति रीत्या क्षणभङ्गवादः कश्चित् वर्तते, बाह्यार्थभङ्गवादोऽपि कश्चित् वर्तते। अतः यथा अस्माकं पञ्चभूतानि सन्ति तद्रीत्या वयं कञ्चन पदार्थं तद्विकारं भौतिकमिति ब्रूमः, तद्वत् तेषां नास्ति तथा। न, परन्तु तदेव कृष्ण दृश्यमानं यदस्ति कृष्णतारा इति तत् भौतिकम् एवं तत् तद् भौतिकं नाम तदपि परमाणुसमुदायः इति तत्र भाष्ये खलु उच्यते। भाष्ये सिद्धान्तपक्षः चक्षुरिन्द्रियं भौतिकम् इति, पूर्वपक्षः आसीत् चक्षुरिन्द्रियम् अभौतिकम् इति। तत्र साङ्ख्यानाम् एषः पूर्वपक्षः इति
अहङ्कारप्रभवानि इमानि इन्द्रियाणि इत्येवं कश्चन पक्षः अस्ति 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 तदनुसृत्य उच्यते वा न तत्र साङ्ख्ये कथमुच्यते साङ्ख्यास्तु वदन्ति भौतिकस्य वस्तुनः कथं स्वभावः यावत् तस्य परिमाणं तावदेव देशं तद्वस्तु व्याप्नोति, अधिकं देशं न व्याप्नोति। यथा परशुः वृक्षं छिनत्ति चेत् यावत् तस्य परिमाणं तावदेव देशं व्याप्नोति, अधिकं न व्याप्नोति। चक्षुरिन्द्रियं तु कथमस्ति, महान्तं पदार्थं गृह्णाति, महत्तरं महत्तमं च गृह्णाति, अणुपदार्थम् अणुतरं तदोपि अणुतमं पदार्थं गृह्णाति। पृथ्वग्रत्वात् अग्रत्वात् न इदं मास्तु, इदं सर्वं सिद्धान्ते भवति। न तदेव खलु महत्तरं न महत्तमं गृह्णाति तदेव चेत् इदं सिद्धान्ते भवति। साङ्ख्यमते स्थित्वा इदं न उपादनीयं। ते तु भूतस्य स्वभावः कः, भौतिकस्य वस्तुनः स्वभावः कः, यावत् तस्य परिमाणं तावत् परिमाणकं वस्तु गृह्णाति। यथा आचार्यैः उक्तं तथा किं तत्र स्वतोऽधिकपरिमाणमन्न गृह्णीयात् इति। इदं सर्वं साङ्ख्यपूर्वपक्षनिरूपणावसरे अस्ति खलु। एवम् अतः तत्र बौद्धानां सम्मतम् एतत् इति वक्तुं शक्यते वा इति तस्याः प्रश्नः। इयं युक्तिः तत् पक्षे न उपपादिता इत्येव मम भेदः। इदानीं भवद्भिः उपपाद्यते एषः पूर्वपक्षो वा अथवा अन्यो वा? अत्र एषः पूर्वपक्षः तावत् साङ्ख्यानाम् अत्र युक्तिः अन्या। भूतस्य स्वभावमादाय तैः उक्तं। तदेव अत्र चक्षुरिन्द्रियं न भौतिकं स्पष्टम्। एवं तत्र तु अन्वयव्यतिरेको आदाय केवलं पूर्वपक्षः उपादितः। अन्यः मन्यते विज्ञानात्मकम् एवं यदि तस्य सत्ता स्वीक्रियते तर्हि किं भवति, तत्र बाह्यप्रत्यक्षवादो तस्य खण्डनं भवति। तत्र विज्ञानात्मकं सर्वं तेषां विज्ञानात्मकं। तदेव मया तदेव उक्तं, रूपविज्ञानं रसविज्ञानम् इति उच्यते। अत्र बौद्धः कः किमुच्यते, यः बाह्यार्थं न मन्यते सः वा, क्षणभङ्गं मन्यते वा सः वा इति तु स्पष्टतया नोक्तमस्ति। बौद्धाः एवं वदन्ति इत्येव वर्तते। माध्यमिकाः वा अथवा इति तु तथा स्पष्टः उल्लेखो नास्ति। एवं तत्र उभयत्र एकं तु समाधानं समानं, पृथक् पृथक् यद्यपि खण्डनं कृतं तथापि पृथक् पृथक् समाधानं यद्यपि वर्तते तथापि एकम् अनुगतम् अस्ति। प्रदीपदृष्टान्तः अत्र वर्तते। सिद्धान्ते साङ्ख्य मतम् यदि चिन्तयामश्चेत् यथा एकः एव प्रदीपः, यथा भवता उक्तं, तस्य पृथ्वग्रता भवति इति कृत्वा स्वतोऽधिकपरिमाणवन्तम् अर्थमपि प्रकाशयति। प्रदीपः वर्तते तस्य तु भौतिकत्वं तैः स्वीकर्तव्यम् इति कृत्वा प्रदीपे व्यभिचारो भवति। अस्य नियमस्य स्वतोऽधिकपरिमाणवतः ग्रहणं न भवति इति। बौद्धपक्षे इति चिन्तयामश्चेत् तत्र कथं भवति, कृष्णतारा सत्त्वे न, तत्र प्रतीपदृष्टान्तेन तत्र दूषणं वाच्यमस्ति। प्रदीपेन अर्थः प्रकाश्यते, कृष्णतारा तावत् अस्य साधनं प्रत्यक्षस्य। यथा प्रदीपः प्रत्यक्षस्य साधनं तद्वत् कृष्णतारा प्रत्यक्षस्य साधनं। न तु किमुच्यते, प्रदीप एव प्रत्यक्षं। तत्र ईषत् विस्मरणं जायते। अस्तु, अत्रैव स्थापयित्वा अग्रे गच्छामि। यथा स्मर्यते तथा वक्ष्यामि। एवञ्च साङ्ख्यमतस्य अनया रीत्या दूषणं भवति। पुनः चक्षुषः इदमेकं समाधानं प्रतीपदृष्टान्तेन कैश्चित् उच्यते। सिद्धान्ते अग्रे गत्वा इदमपि उच्यते, चक्षुषः रश्मिवत्वं वर्तते। रश्मिवत्वं यस्माद् वर्तते तस्मात् तस्य विषयदेशपर्यन्तं गमनमपि सम्भवति, विषयेण सह सन्निकर्षोऽपि सम्भवति। एवं स्वापेक्षया अधिकपरिमाणवन्तं पदार्थं गृहीतुमपि इदं प्रभवति।
इति एकं वर्तते। अस्य रश्मिवत्वं यद् वर्तते तत्तु अनुमानेन साधनीयं भवति। तैः तत्र उच्यते मध्ये कुड्यं भवति चेत् परितः विद्यमानम् अर्थं चक्षुरिन्द्रियं न गृह्णाति। इदं लिङ्गं वर्तते यत् चक्षुषः रश्मिवत्वं साधयति। यतोहि चक्षुरिन्द्रियम् अत्रैव वर्तते। यदि कृष्णतारा पक्षं चिन्तयामश्चेदपि कृष्णतारा अत्रैव अस्ति। कुड्येन किं कृतं? मध्ये कुड्यमस्ति इत्युक्तौ क्वचित् व्यवधानम् अस्ति। तर्हि कस्य व्यवधानम्? अत्र विद्यमानस्य तु व्यवधानं नास्ति एव। तर्हि मध्ये कश्चित् व्यापारः वर्तते, तस्य व्यवधानं भवद्भिर्वाच्यः। तस्मात् चक्षुरिन्द्रियस्य रश्मयः भवन्ति, तासां व्यवधानं कुड्येन क्रियते इति कृत्वा एतादृश व्यवधानेन रश्मिः अस्य चक्षुरिन्द्रियस्य स्वीक्रियते। तर्हि अस्य प्रत्यक्षं कुतो न भवति? एकम् इतोपि अत्र विषयं वदामि। मध्ये तर्कसङ्ग्रहादिषु ग्रन्थेषु अत्र इन्द्रियलक्षणे मनःपदसार्थक्यम् उच्यते। मनःपदसार्थक्यावसरे प्राचीनमतम् एकम् उच्यते। यदा प्राचीनाः विषयावयवस्य इन्द्रियावयवस्य च संयोगं स्वीकुर्वन्ति इति नीलकण्ठ्यां पठितं तर्कभाषायां वा। किन्तु वार्तिके सः विषयः अस्माभिः अत्र लब्धः। अत्र ते वदन्ति इन्द्रियस्य विषयेण सह यः सम्बन्धः, यः संयोगः उच्यते, सः संयोगः साक्षात् संयोगः इति नियमो नास्ति। क्वचित् संयोगोऽपि भवति। विषयावयवस्य इन्द्रियावयवस्य च प्रथमतः सम्बन्धः संयोगो भवति। तेन संयोगेन अवयविनी संयोगः उत्पद्यते। एवञ्च विषयावयवस्य इन्द्रियावयवस्य च यथा संयोगो भवति, न तथा नोच्यते मया। विषयावयवस्य इन्द्रियावयवस्य च संयोगः। अवयवावयविनोस्तु समवायः। विषयः अवयवी, तस्य अवयवैः साकं तस्य समवायः वर्तते। इन्द्रियम् अवयवी, तस्य अवयवैः साकं तस्य समवायः वर्तते। चक्षुरिन्द्रियस्य बहिर्निर्गतस्य ये अवयवाः सन्ति तेषां विषयावयवेन सह संयोगः। इदानीं यथा अवयव नाम यावान् संयोगः अत्र अधिको भवति तावत् स्फुटतर प्रत्यक्षं भवति। यत्र तु तत्र वैकल्यं भवति तत्र प्रत्यक्षेपि तरतमभावः उपपादनीयो भवति। एवञ्च यः संयोगः विषयेण सह स साक्षात् संयोगः इति न वक्तुं शक्यते। संयोगः एव तत्र वाच्यः इति एकः विषयः अत्र वार्तिके उपपादितः। कायपुस्तकसंयोगः तद्वत् अपरोपि विषयः। तर्हि इन्द्रियस्य इदानीम् अनया पृष्टमासीत् प्रत्यक्षं कुतो न भवति? चक्षुरिन्द्रियं यदि रश्मिवत् तर्हि तद् रश्मीनां प्रत्यक्षं कुतो न जायते? तदा उच्यते उद्भूतरूपम्। अत्र भाष्यरीति अन्या वार्तिक अन्यारीतिः उद्भवः कश्चित् विशेषः रूपस्य वर्तते। यत्र रूपे उद्भवो भवति तस्य रूपस्य तद् रूपवतश्च प्रत्यक्षं जायते। एवञ्च चक्षुरिन्द्रिये रूपं तु अस्ति, तैजसत्वाद् रूपं तु अस्ति, किन्तु तस्मिन् गुणे उद्भवनामकः कश्चित् प्रकर्षो नास्ति। सा धर्मः उद्भवरूपः तत्र नास्ति, तस्मात् तस्य प्रत्यक्षं न जायते। तत्र चातुर्विध्यं तस्य द्रव्यस्य तैः उपपादितमस्ति। यथा आदित्यरश्मिः तत्र उद्भूतरूपं वर्तते, उद्भूतस्पर्शश्च वर्तते, तस्य प्रत्यक्षं जायते। उद्भूतरूपवत्वा तस्य प्रत्यक्षं जायते। दीपप्रभा तत्र उद्भूतरूपमस्ति, उद्भूतस्पर्शस्तु नास्ति,
उद्भूतरूपवत्वात् तस्य प्रत्यक्षं जायते। तप्तवारिस्थं तेजः, तस्य उद्भूतस्पर्शस्तु अस्ति, उद्भूतरूपं नास्ति, तदभावात् तस्य प्रत्यक्षं न जायते। चतुर्थं वर्तते किं नायनं तेजः, तस्य उद्भूतस्पर्शवोऽपि नास्ति, उद्भूतरूपमपि नास्ति, अतः तस्य प्रत्यक्षं न जायते। तत्र प्रत्यक्षाभावे तु उद्भूतरूपाभावः एव अत्र प्रयोजकः। एवञ्च अत्र उभयं नास्ति इति चातुर्विध्यं तत्र तैः वार्तिके सम्पादितं। तस्मात् उद्भूतरूपाभावात् अस्य प्रत्यक्षं न जायते। अन्यदपि तैः उदाहरणं दर्शितं, यथा हेमन्त ऋतौ शैत्यं भवति, जलसम्बन्धादेव तत्र शैत्योपलब्धिर्जायते। तत्र जलकणेषु उद्भूतरूपं न भवति, तस्मात् उद्भूतस्पर्शस्तु भवति, शैत्यं तु अनुभूयते, किन्तु तस्य प्रत्यक्षं न जायते। एवम् एवं ग्रीष्म ऋतौ तेजसी अपि एवं द्रष्टुं शक्यते। तद्वत् चक्षुरिन्द्रिय वदतु। न, महत्वाभाव प्रयोजकः वक्तुं न शक्यते। महत्त्वं तु चक्षुरिन्द्रिय अस्ति। कस्य? न, महत्त्वं तु अस्ति, तस्य स्पर्शः अनुभूयते खलु। यदि कथमस्ति, परमाणौ द्वणुके उभयत्र महत्त्वं नास्ति, त्रसरेणौ प्रभृति द्रव्ये महत्त्वं वर्तते। तस्मात् अनुभूयमानस्य द्रव्यस्य भवता अवश्यं त्रसरेणुत्वम् अथवा तदपेक्षया अधिकपरिमाणकत्वं वा स्वीकर्तव्यं, तर्हि तत्र अवश्यं महत्त्वम् अस्ति। एवञ्च अत्र उद्भूतरूपाभावात् अस्य प्रत्यक्षं न जायते। एवमपि अत्र बहवः विषयाः अत्र सन्ति। इतोपि एकवादनसमयः जातः, पञ्चनिमेषाः सन्ति एकवादने। अस्तु, तेषां तस्यैव आदौ आसीत्। अस्तु। एवञ्च निर्णीतः आसीत् अर्धहोरा इति। एवञ्च एवं रीत्या तत्र तत्र बहवः विषयाः प्रसृताः सन्ति। तर्हि चक्षुरिन्द्रियस्य एकत्वम् इति एकः पक्षः वर्तते, सिद्धान्तः अत्र मया निवेदितः। तस्य रश्मिवत्वं, भौतिकत्वं, तैजसत्वं च सिद्धान्ते अस्य स्वीक्रियते। पुनः मध्ये एकत्र शाखाचन्द्रमसोः तुल्यकालग्रहणम् इति कस्य पक्षः आसीत्, सोऽपि दूषितः वर्तते भाष्ये। शालिकाचार्यमतं यद् दिनकर्यां वर्तते, अत्र शालिकाचार्यमतम् इति तु न उक्तं, किन्तु इदमात्रम् उक्तं, चक्षुरिन्द्रियस्य किमुच्यते, उद्भूतस्पर्शवत्वम् अस्ति, अनुद्भूतस्पर्शवत्वम् अस्ति, अनुद्भूतरूपवत्वं च अस्ति। बहिः यत् तादृशं तेजः वर्तते, तेन सह तस्य सम्बन्धो भवति चेत् अधिकपरिमाणकम् इन्द्रियं भवति, तत्सम्बन्धात् द्रव्यस्य प्रत्यक्षं, शाखाचन्द्रमसोः तुल्यकालग्रहणम् इत्युक्ते तत्रापि बहवः अन्ये दोषाः तत्र उपपादिताः सन्ति। अत्र तु वार्तिके शाखाचन्द्रमसोः तुल्यकालग्रहणम् इति दोषः नोक्तः, अपि तु येषाम् इन्द्रियाणां समानता नास्ति, तेषामपि समानं प्रत्यक्षं स्यात्। यदि बहिः निर्गत्य यत् तेजः तेन सह मिलित्वादि महदिन्द्रियं जायते इति स्वीकुर्मः, तर्हि प्रत्यक्षे यद् वैषम्यं तन्न स्यात्। अतः एवं रीत्या अत्र विषयः वर्तते। अत्र विरमामि। मम अस्मिन् कर्मणि यैः व्यापारः कारितः तान् सर्वान् अपि अत्र नत्वा कार्तज्ञं प्रदर्श्य मम विषयम् उपसंहरामि। सन्दीपशर्मभिः इन्द्रियपरीक्षा इति विषये सम्यक् उद्बोधनं कृतं। मध्ये आगतानाम् आकाङ्क्षाणां समाधानमपि सम्यक् विहितमस्ति। सान्दर्भिकं धन्यवादान् समर्पयामि। अधुना आचार्याः
विष्णुपदमहापात्रवर्याः न्याय एवं पाश्चात्यदर्शनदिशा प्रत्यक्षविचारः इति विषयमधिकृत्य अस्मान् उद्बोधयन्ति। श्रीगुरुभ्यो नमः। तत्र समुपस्थिताः न्यायशास्त्रविशारदाः आचार्याः, अस्य कार्यक्रमस्य समन्वयकाः हल्लवर्याः, एवञ्च पत्रप्रस्तुतरूपेण अत्र सम्प्राप्ताः सन्दीपकुमारमहोदयाः, एवञ्च तत्र हितेशमहोदयः, पुनश्च सञ्चालकाः अस्माकम् आचार्याः श्यामसुन्दरमहोदयः, मीमांसाविभागस्य आचार्याः अस्माकं ताताचार्यमहोदयाः, एवञ्च अत्र उपस्थिताः आचार्याः सर्वान् अभिवन्द्य प्रणम्य च सामान्यतया किञ्चित् अत्र प्रत्यक्षविषये तत्र न्यायसूत्रकाराणां यत् लक्षणमस्ति, एवञ्च तत्र लक् महोदयस्य, जान् लक् महोदयस्य या दृष्टि विद्यते तदेव अत्र उपस्थाप्यते। यतोहि अत्र तु मया एका नवीना परम्परा अत्र दृष्टा। संगोष्ठ्यां तु एकं पक्षमेव उदयकृत्य एव अत्र विचारः भवति, तत्तु मदीय ज्ञानाय एव कल्पते। एतादृशी व्यवस्था तु अस्माकम् उत्तरभारते तथा नावलोक्यते। इदमेव शृङ्गेरी परिसरस्य एव वैशिष्ट्यम्। अस्माकं तथा तु संगोष्ठी भवति, आदौ तु व्याख्यानं भवति, तदनन्तरं पुनः जिज्ञासा अस्ति चेत् जिज्ञासाया उपादानं भवति। आचार्येपि तत्र ज्ञातमेव, वाराणस्यामपि तथा भवति एव, काश्यामपि। तर्हि सामान्यरूपेणैव केवलं न्यायशास्त्रे या प्रत्यक्षप्रक्रिया अस्ति तदेव अत्र उच्यते। तत्र प्रत्यक्षसूत्रमस्ति इन्द्रियार्थसन्निकर्षोत्पन्नं ज्ञानम् अव्यपदेश्यम् अव्यविचारि व्यवसायात्मकं प्रत्यक्षम्। अर्थात् इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षम्। इन्द्रियस्य विषयेन सह संयुज्य यद् ज्ञानं भवति तदेव प्रत्यक्षं भवति। अर्थात् तत्र पदत्रयं किमर्थं? घटो अस्ति चेत् घटस्य प्रत्यक्षं कथं भवति? तर्हि चक्षुन्द्रियं भवति, चक्षुन्द्रियेण सह घटस्य सम्बद्धः भवति, तेन अयं घट इति प्रत्यक्षं भवति। तत्र विशेषणत्रयं किमर्थमिति जिज्ञासा उदेति। तदर्थम् आचार्य तत्र किं कृतं? भाष्यकार्ये विषयतः तत्र पदत्रयं तु अतिव्याप्ते वारणार्थम् अव्यभिचारि पदेन तत्र ब्रह्मभिन्नत्वं गृह्यते, एवं अव्यपदेस्य शब्देन तत्र शाब्दभिन्नत्वं गृह्यते, एवं व्यवसायात्मकत्वेन निश्चयात्मक संशयभिन्नत्वम् इति गृह्यते इति आचार्याणाम् आशय विद्यते। यदा मरुमरीचिकासु उदकम् इति यद्भानं भवति तत्र अतिव्याप्ते परिहारार्थं तत्र अव्यभिचारिति पदम्, एवञ्च तत्र संशये अतिव्याप्तिवारणाय तु व्यवसायात्मकं पदम्, एवञ्च शाब्दे अतिव्याप्तिवारणाय अर्थात् तत्र वारणाय तु अव्यपदेस्य पदम् इति उक्तम्। अर्थात् शाब्दभिन्नत्वे सति भ्रमभिन्नत्वे सति व्यवसायात्मकत्वे सति इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षमिति। परन्तु तत्र विशेषणत्रयस्य उपादानम् अनावश्यकमिति वाचस्पतिमिश्रैः तत्र उद्घाटितं वार्तिकतात्पर्यटीकायां। विशेषण एकमेव अस्तु, तत्र अव्यभिचारिपदेनैव भ्रमभिन्नस्य वारणं भवति चेत् तर्हि विशेषणद्वयं तु तत्र प्रत्यक्षभेदस्य संग्रहार्थमेव, अर्थात् निर्विकल्पक प्रत्यक्षस्य बोधनाय तत्र तु अव्यपदेश्यमिति, एवञ्च सविकल्पस्य बोधनाय तु तत्र व्यवसायत्वमिति पदम् उपात्तम्। एतादृशरीति तु अस्माभिः तत्र प्राप्यते। पुनः सन्निकर्षविषये तु भाष्यकारे तथा नास्ति, साक्षात् अस्माभिः न प्राप्यते, परन्तु वार्तिके एव षोडश सन्निकर्ष इति वार्तिके आदौ एव संसूचितं। परन्तु तस्य सन्निकर्षस्य विषयेपि न्यायतत्त्वालोके तु किञ्चित् वैचित्र्यम् अस्माभिः परिलक्ष्यते। तत्र सप्तः सन्निकर्षः इति तेषाम् आशय भवति, अर्थात् संयोगः संयुक्तसमवायः इति तु अस्ति एव, योगधर्मभेदेनापि सप्तविधः सन्निकर्ष इति तत्र द्वितीयवाचस्पतिमिश्राणाम् अभिधानं तत्र विद्यते। मन्ये तु अग्रे गत्वा तु नव्यनैयायिकैः तत्र योगजसन्निकर्ष इति अलौकिकसन्निकर्षमाध्यमेन तस्यैव उद्घाटनं तैः कृतम्। एवञ्च तत्र
षष्ठी यः सन्निकर्षः अस्ति अर्थात् विशेषणविशेष्य भावः तस्यापि परिष्कारः तत्त्वालोके आचार्यैः कृतं विशेषणस्य विशेष्यञ्च विशेष्य विशेषणं तयोर्भावः विशेषणविशेष्य भावः अर्थात् विशेषणता अपि सन्निकर्षः विशेष्यता अपि सन्निकर्षः इन्द्रियसम्बद्ध विशेषणता एवञ्च इन्द्रियसम्बद्ध विशेष्यता सन्निकर्षः इति तत्रापि परिष्कृतं विद्यते। परन्तु ज्ञानस्य किं मूलं भूतं कारणं भवति इति यदा जिज्ञासा भवति तत्र तु अस्माभिः इन्द्रियार्थसन्निकर्षः पुनः प्रत्यक्षज्ञानमिति उच्यते। कुत्रचित् तत्र व्याप्तिज्ञानं पुनः कुत्रचित् अस्माभिः पदज्ञानं वा सादृश्यज्ञानम् इति उच्यते। परन्तु तत्र जान् लक् तथा वदति तत्र ज्ञानस्य मूलभूतं कारणं किं भवितुम् अर्हति तत्र भवति अनुभवः। यतोहि पाश्चात्यसम्प्रदाये वादत्रयम् अस्माभिः परिलक्ष्यते। तत्र बुद्धिवादः एवञ्च तत्र अनुभववादः एवञ्च विज्ञानवादः। विज्ञानवादेषु तत्र आगच्छन्ति अस्माकं काण्ट् महोदय आगच्छन्ति एवञ्च तत्र हेगल् महोदय। बुद्धिवादे तु डेकार्त् स्पिनोजा एते आचार्याः आगच्छन्ति एवञ्च अनुभववादे तु जान् लाक् प्रथमतया तदनन्तरं तु बर्कले तदनन्तरं तु हिम् एते आगच्छन्ति इन्द्रियानुभववादे। तर्हि इन्द्रियानुभववादे ते कथं ज्ञानस्य मूलभूतं यत् कारणं भवति तत्तु इन्द्रिय अनुभवः। इन्द्रियम् अतिरिच्य किमपि ज्ञानं भवितुं नार्हति। तर्हि इन्द्रियम् अतिरिच्य यदि ज्ञानं भवितुं नार्हति तर्हि तादृशं ज्ञानं कतिविधं तर्हि तैः उक्तं तत्र द्विविधं भवति। बाह्य इन्द्रियम् अङ्गीक्रियते, इन्द्रियमपि अङ्गीक्रियते एवञ्च मनसः अपि ग्रहणं तैः क्रियते। तर्हि तत्र उच्यते अनुभवपदेन तत्र इन्द्रियानुभवः एव ग्राह्यः। अनुभवः तु बाह्य एवं आभ्यन्तरभेदेन द्विविधं क्रियते। तत्रापि तत्त्वद्वयं सङ्कल्प्यते, एकं संवेदनम् अपरं च स्वसंवेदनं, सेन्सेशन् एण्ड् रिफ्लेक्शन् इति तेषां दृष्टि विद्यते, दैविध्यं विद्यते। तत्र संवेदने तु किं भवति अर्थात् अस्माकं मते तु सुखादि प्रत्यक्षे तु मनसः कारणत्वं स्वीक्रियते, इन्द्रियत्वं स्वीक्रियते। रूपादि प्रत्यक्षे तु चक्षुष इत्यादिकं कारणत्वम् अस्माभिः स्वीक्रियते। परन्तु तेषां मते तु स्थितिः भिन्ना विद्यते। अर्थात् अस्माकं स्थितिः किं विद्यते तत्र ज्ञानम् आत्मनि तिष्ठति। तर्हि अवच्छेदकता सम्बन्धेन शरीरं ज्ञानं जनयति आत्मनि एवञ्च जनकताख्यसम्बन्धेन इन्द्रियम् आत्मनि ज्ञानं जनयति। परन्तु तत्र चतुर्धा विभक्तः तत्र बहवः प्रस्थितः। अर्थात् इन्द्रियं संवेदनं द्वारेणैव अर्थात् इन्द्रिय संवेदनं तत्र एवं उक्तं संवेदने स्वसंवेदने इति उभयमाध्यमेन ज्ञानम् आत्मनि प्रविशति। आत्मा कीदृशं भवति यथा अस्माकं मते तु ज्ञानम् आत्मा चेतनं भवति। यतोहि पूर्वं चेतनम् आसीत् न वा तर्हि अस्माभिः उच्यते न आत्मा चेतनं भवति, ज्ञानयोगेन चैतन्यम् अवधारयति। परन्तु तेषां मते तु ज्ञानं तु आत्मा तु भवति शुद्ध कर्गदस्वरूपम् अङ्गीक्रियते परन्तु शुद्ध कर्गदस्वरूपं तत्र किमपि नास्ति। कर्गदस्वरूपं कागज पेपर व्हाइट पेपर हाँ भौतिकं नहीं आत्मा तथा भवति स्वच्छं भवति परन्तु तत्र किमपि ज्ञानं नास्ति, किमपि तत्र तत्त्वं नास्ति। शरीरातिरिक्तम् आत्मतत्त्वम् इन्द्रियातिरिक्तम् अपि इन्द्रियातिरिक्तत्वम् अस्माकं मते यथा अस्ति तथैव स्वीक्रियते। परन्तु अस्माकं मते तु ज्ञानस्य आधारः भवति तथा नाङ्गीक्रियते। आत्मतत्त्वं चेतनं वा अचेतनं वा तन्मते तेषां मते तु आत्मतत्त्वं चेतनं भवति, चेतनं भवति। परन्तु तत्र बर्कले मते तु तत्र चेतनं नास्ति, जडवत् भवति। तत्र किं प्रमाणं चेतनः आत्मा अस्ति इत्यत्र? तथा तु अस्माकं यथा चिन्तनम् आचार्यकृतं तथा तत्र नास्ति। केवलं ज्ञानं भवति इति अस्माकं ज्ञानं भवति तर्हि ज्ञानस्य आधारत्वेन किमपि तत्त्वम् अपेक्षते तादृशं तत्त्वं चेतनात्मक आत्मतत्त्वम् अस्माभिः अङ्गीकर्तुं शक्यते। विना प्रमाणं तैः अङ्गीक्रियते वा? तथा तु सपोजिशन् इति
एवं स्वीकुर्मः, किं स्वीकुर्मः। भवति पश्यामः, पश्यामः उत्पादयितुं अग्रे। शक्यते वा? हाइपोथिसिस् इति वदामः। वदामि, परन्तु अस्माकं मते यथा तु शास्त्रीयप्रमाणं वा श्रुतिवाक्यम् इत्यादिकं दीयते तथा नास्ति तेषां मते तु। एवं रीत्या तु तत्र पुनः तत्र ज्ञानं किं भवति, उभयविधं भवति। यथा सरलविज्ञानं विकलविज्ञानम् इति जैनदर्शने उक्तं, तत्रापि किञ्चित् संयोज्य सरलविज्ञानम् एवञ्च विकलविज्ञानम् इति तेषाम् आशय विद्यते। तत्र सरलविज्ञानेन किं क्रियते, तत्र सरलविज्ञानमपि द्विविधं भवति, एकं मिश्रविज्ञानम् एकं तु अमिश्रात्मकविज्ञानम्, उभयमपि तैः स्वीक्रियते। तर्हि किं क्रियते तत्र, अर्थात् आत्मा सरलविज्ञानं विज्ञानं निष्क्रियेण गृह्णाति। यत् सरलविज्ञानमस्ति, अर्थात् सरलविज्ञानं नाम संवेदनात् एव ज्ञानं भवति, स्वसंवेदनात् च मिश्रविज्ञानं भवति। तत्रापि कारणं दत्तं कि संवेदनं यदा भवति, पूर्ववर्ती यः घटः भवति तस्य घटविषयकं यत् ज्ञानं भवति, संवेदनात्मकं ज्ञानं भवति, तेन ज्ञानेन किं भवति, तत्र सरलविज्ञानं भवति। परन्तु आन्तरिकं यद् अनुव्यवसायादिकम् अस्माभिः स्वीक्रियते, यदा तु अस्माकं मते तु अनुव्यवसायात्मकं भवति, तेषां मते तु तत्तु मिश्रविज्ञानं भवति, अन्तरिन्द्रियेण भवति, अर्थात् मनसा भवति इति। ज्ञानं भवति, किं तत् ज्ञानद्वयमत्र? अर्थात् इन्द्रियसम्बद्धेन घटस्य यद् ज्ञानं भवति तत् संवेदनात्मकं भवति। तादृशं संवेदनं कथं घटज्ञानम् आत्मनि गच्छति, तदर्थं मध्ये तु ते स्वसंवेदनमिति आन्तरिकं ज्ञानं स्वीक्रियते, अनुव्यवसायात्मकं। संवेदनमिति प्रत्यक्षमुच्यते, प्रत्यक्षं भवति। अर्थात् संवेदनं तु बाह्यप्रत्यक्षं, स्वसंवेदनमिति आन्तरप्रत्यक्षम्। अनेन प्रकारेण दृष्टि तत्र विद्यते। नाममात्रपरिवर्तनं तावदेव मन्ये तु तथा एव भवति। एवं तु तत्र चतुष्टयमपि तैः प्रदर्शितम्, एकस्य इन्द्रियस्य संवेदनद्वारैव आत्मनि प्रविशति गन्धरूपरसादयः, इदं तेषां वाक्यमस्ति। एकस्य इन्द्रियस्य संवेदनद्वारा, द्वारं तु संवेदनं, संवेदनद्वारैव तत्र ज्ञानं रूपादिविषयकं यद् ज्ञानं भवति तद् आत्मनि प्रविशति। संवेदनद्वारा ज्ञानं प्रविशति इत्यत्र संवेदनं ज्ञानमिति पृथक् पृथक् ज्ञानद्वयं वा? संवेदनं ज्ञानम् एकमेव। संवेदनद्वारा ज्ञानम् अन्तः प्रविशति, अर्थात् मार्गस्तु संवेदनं। संवेदनं नाम प्रत्यक्षम्। आम्, रूपरसादीनां संवेदनं भवति, तेन ज्ञानम् अन्तः प्रविशति। किं ज्ञानं प्रविशति? संवेदन अतिरिक्तं ज्ञानम् अन्तः प्रविशति, रूपादिविषयकं ज्ञानं। संवेदनं ज्ञानमिति अत्र पृथक् ज्ञानद्वयं स्वीकृतं वा? तदेव वा? तदेव प्रत्यक्षं द्विविधम्, आन्तरम् एवञ्च तत्र बाह्यं। बाह्यं संवेदनात्मकं भवति, आन्तरं तु स्वसंवेदनात्मकं तु। अतएव संवेदनम् अर्थात् रूपादीनां यत् ज्ञानं भवति तत् संवेदनद्वारैव आत्मनि गच्छति। अर्थात् आदौ बाह्यप्रत्यक्षं ज्ञानं ज्ञानद्वारा अन्तर्गच्छति। ज्ञानं अनुव्यवसायात्मकं, प्राथमिकं संवेदनात्मकं ज्ञानं, तदनन्तरं द्वितीयम् अनुव्यवसायात्मकं। व्यापारिणो भेदः भवति खलु? आम्, इदानीं द्वारं किं संवेदनं स्वीक्रियते। द्वारं तर्हि व्यापारी कः? व्यापारी तत्र भवति रूपादिविषयः एवं स्वीक्रियते। न भवद्भिः ज्ञानम् अन्तः प्रविशति इत्युक्तं संवेदनद्वारा। इदानीं विषयः प्रविशति वा ज्ञानं प्रविशति? विषय, रूपादयः ये विषयाः सन्ति, विषयाः प्रविशन्ति, ज्ञानद्वारा प्रविशन्ति। एकम् अयमेव पक्षः। द्वितीयपक्षः अन्यच्च यथा भारतीयदर्शनेषु या रीतिः सैव तेषां रीतिर्भवेत् इत्यपि नास्ति। अन्यच्च संवेदनादिशब्दाः तेषां न स्युक्तम्। यथा अत्र संवेदनं ज्ञानम् इति शब्दाः सन्ति, ते शब्दाः तेषां न स्युः। तेषाम् एवं भवति, तत्र दत्तं रिफ्लेक्सन् इति शब्दः, स्वसंवेदनं। सेन्सिटिव् रिफ्लेक्टिव् भवति रसवादौ। तदेव तत्रापि शब्दस्य तैः आङ्ग्लभाषायां तु एते शब्दाः तु नैव भवन्ति, तत्र तेषां शब्दाः आङ्ग्लभाषायां भवन्ति खलु, तस्य शब्दस्य एतैः अनुवादः क्रियते हिन्दीभाषायां क्रियते।
परन्तु एते शब्दाः तेषाम् अभिप्रेताः वा न अभिप्रेतमर्थं बोधयन्ति वा न वा इति तथैव तु ग्रन्थानां तु तेषां पाश्चात्यग्रन्थानां प्रकाशनं विद्यते तद्रीत्या अस्माभिः एव ज्ञानं क्रियते परन्तु यदि तत्र संवेदनं स्वसंवेदनं यदि विरुद्धं स्यात् वा तस्य सत्ता न स्यात् तर्हि ये पाश्चात्याः दार्शनिकाः सन्ति भारते तेषां विरोधो भवेत् तथा न भवति मन्ये तु तत्रैव तेषामपि रुचिः अस्ति तात्पर्यम् अस्ति अपरं च अस्ति गति आकारादयः घटस्य यो हि आकारः गमनक्रिया भवति तेषां कथं ज्ञानम् आत्मनि प्रविशति तदर्थं ते उक्तम् एकाधिकस्य इन्द्रियसंवेदनद्वारैव आत्मनि प्रविशति विस्तारगति एकाधिक तत्र अधिकमपि इन्द्रियाणाम् अपेक्षा विद्यते अर्थात् रूपप्रत्यक्षे तु केवलं चक्षुरिन्द्रियं भवतु परन्तु आकारविषये तु तत्र इन्द्रियद्वयं वा भवतु एकमेव चक्षुरिन्द्रियं भवति इति वक्तुं न शक्यते तर्हि एकमेव प्रत्यक्षम् एकेनैव इन्द्रियेण जायते इति न नाम घटः वर्तते तस्य रूपं चक्षुरिन्द्रियेण गृह्यते परन्तु किन्तु घटस्य यः आकारः सः अन्येन इन्द्रियेण एकात्रित इन्द्रियेण ग्रहीतुं शक्यते एवञ्च अंतःकरणस्य स्वसंवेदनद्वारैव आत्मनि प्रविशति स्मृतिः सन्देहः अस्माकं मते तु संस्कारमात्रजन्यं ज्ञानं स्मृति उच्यते तत्र आदौ तु इन्द्रियानुभवः तज्जन्य पुनः संस्कारः तदनन्तरं पुनः स्मृतिः भवति तत्रापि किं भवति स्मृति सन्देह संकल्प आदयः कथं भवितुम् अंतःकरणद्वारेणैव अर्थात् स्वसंवेदनद्वारेणैव यद् ज्ञानं भवति तदपि तत्र आन्तरिकप्रत्यक्षं पूर्वं यदुक्तं तत्तु बाह्यप्रत्यक्षं मन्ये तु साक्षादेव व्यवसाय अनुव्यवसाय इति न उच्यते स्वसंवेदनं स्वसंवेदनमाध्यमेन अनेयो ग्रहणं भवति इति वक्तुं शक्यते पुनश्च तत्र सुखदुःखादि विषये तु अस्माकं या अस्ति अर्थात् तत्र आत्मगतं यत् सुखम् अस्ति तस्य प्रत्यक्षे मनः संयोगः अस्माभिः क्रियते मनसंयुक्तः समवायः स्वीक्रियते सुखत्वजातिप्रत्यक्षे मनसंयुक्तः समवायः अस्माभिः स्वीक्रियते मनसंयुक्त समवाय संबंध समवेत समवाय संबंधेन सुख प्रत्यक्षे मनसंयुक्त समवाय संयुक्त समवेत समवाय सन्निकर्षेण तो सुखत्वजाते प्रत्यक्षं भवति परन्तु तद्वत् अत्रापि सुख प्रत्यक्षे कीदृशी स्थितिः भवति तदापि तत्र उच्यते बाह्य इन्द्रियस्य संवेदनेन अंतरिन्द्रियस्य स्वसंवेदनं च आत्मनि प्रविशति अर्थात् उभयमपि अपेक्षते तत्र बाह्य इन्द्रिय संवेदनमपि अपेक्षते एवञ्च आन्तरिक स्वसंवेदनमपि अपेक्षते अर्थात् मनेन्द्रियमपि अपेक्षते बाह्य इन्द्रियमपि अपेक्षते तेन भवति परन्तु अत्र अस्माकं मते तु तथा नास्ति सुखप्रत्यक्षे बाह्येन्द्रियस्य कारणतः अस्माभिः नाङ्गीक्रियते परन्तु एतेषां मते तथा अस्ति अत्रैव किञ्चित् वैचित्र्यम् अस्माभिः परिलक्ष्यते तो अनेन प्रकारेण तत्र तु आचार्याणां विचारः तत्र विद्यते न्यायशास्त्रे तु तथा अस्माभिः तु प्रायः आचार्याणां तु इन्द्रियवादः एवञ्च जैनानां या अभिप्रायः अस्ति तदपि अस्माभिः अत्र उपादितं तत्रापि पुनः इन्द्रियाणां प्राप्यकारित्वम् अस्ति न वा आचार्यैः तत्र उपपादितं सन्निकर्षवादेपि तत्र लौकिकसन्निकर्ष अलौकिकसन्निकर्षवादः अस्माभिः अत्र परिलक्ष्यते न्यायशास्त्रे परन्तु तथा वेदान्तशास्त्रे तु संयुक्तसमवाय इत्यादि स्थले तु तादात्म्यम् इत्यादिकं तैः गृह्यते अनेन रीत्या तु तत्र अनया रीत्या तु तत्र विचारः विद्यते एतदेव अत्र उपस्थाप्य अत्रैव विरमामि धन्यवादः नमो नमः महापात्रवर्यैः न्यायदर्शनरीत्या एव पाश्चात्यरीत्या च प्रत्यक्षं कथं जायते इति सुष्ठु प्रतिपादितं तेभ्यः सान्दर्भिकं धन्यवादान् वितनोमि अधुना गुरुवर्यान् सम्प्रार्थये विद्वत्सम्माननार्थं प्रथमतः विष्णुपदमहापात्रवर्याः सम्मान्यन्ते एते च वसिष्ठत्रिपाठिवर्यैः अधिगतन्यायशास्त्राः एवं तत्र लाल् बहदूर् शास्त्री विश्वविद्यालये छात्रान् पाठयन्तः प्रातः सायं च आन्लैन् पाठोपि एतैः क्रियते इति श्रुतं बहु श्रुताः एतादृशी स्थितिः आसीत् चेत् मया ज्ञातं चेत् तर्हि
किमपि परिकृत्येव परन्तु दिनद्वय प्रागेव अस्माभिः श्रुतं तत्र गन्तव्यमस्ति राङ्कवादिप्रदानेन आचार्यान् सम्मानयन्तु इति गुरुवर्यान् सम्प्रार्थये। ताताचार्यवर्यान् सम्प्रार्थये आचार्यान् सम्माननार्थम्। सन्दीपशर्मभ्यः सम्माननं वस्त्रादिप्रदानेन सम्माननं कुर्वन्तु इति आचार्यान् गुरुवर्यान् सम्प्रार्थये। एते जगद्गुरूणामपि अत्यन्तं प्रीतिपात्राणि सन्ति। महागणपतिवाक्यार्थविद्वत्सभायां स्वीयवाक्यार्थमपि प्रतिवर्षम् उपस्थापयन्ति। स्वर्णाङ्गुलीयकेन सम्मानिताः आचार्याः अस्मद् सौभाग्यवशात् अत्र सम्प्राप्ताः, तेभ्यः सम्माननम्। हितेश शर्मणः सम्माननं भविष्यति। अस्माकं न्यायविद्याशाखायाः शोधच्छात्रः अयं जैनदर्शने प्रत्यक्षविचारः इति विषयमधिकृत्य सम्यक् अनेन भाषितं, तस्य सम्माननम्। अतः सर्वेभ्यः पुनरपि कार्तज्ञं वितनोमि। आचार्येभ्यः सन्दीपशर्मभ्यः विष्णुपदमहापात्रवर्येभ्यश्च कार्यशालापक्षतः विद्यापीठपक्षतश्च धन्यवादान् वितरोमि। इदानीं शान्तिमन्त्रेण सभेयं समाप्यते। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वे भोजनार्थम् आगच्छन्तु। छात्राः अध्यापकाः